परतत्त्वे सदा लीनो रामकृष्ण समाज्ञया यो धर्मस्थापनरतो वीरेशं तं नमाम्यहम् वीरेशं तं नमाम्यहम्। श्री गुरुभ्यो नमः। हरिः ओम। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्या स्वरूपान्तां शारदां प्रणमाम्यहम्। ह्यस्तने पाठे क्वचित् सन्देहः अस्ति चेत् वदतु। आचार्यः, भवन्तः किञ्चित् वदन्तः आसन्, कुत्र क्लेशः? किं कुत्र? न तस्य पाठस्तु इदानीं न जातः वर्तते। ततः पूर्वं यदा शाब्दबोधीयविषयतायां भिन्नत्वनिवेशः कृतः आसीत् खलु, तस्मिन् स्थले त्रयाणामपि बाधः भवति। द्वयोः शास्त्रयोः बाधापत्तिः प्रदर्शिता। एवञ्च अमीमृजत् इत्यत्र उर्रित् इति शास्त्रेण मृजेर्वृद्धि इत्यस्य अपवादत्वात् बाधः न स्यात् इति दोषः दत्तः आसीत् खलु। तद्दोषवारणाय शाब्दबोधीयविषयतायां इक् पद प्रयोज्य शाब्दबोधीय अथ च री पद प्रयोज्य शाब्दबोधीय विषयता भिन्नत्व निवेशः कृतः आसीत्। तत्र न अवगतम्। अस्तु, भवताम् एवं सैकत् जी तो अस्माभिः चिन्तितं परत्वात् बाधः कर्तुं शक्यते। पूर्वं यथा ग्रन्थकाराणां कः आशयः इत्युक्ते इक् पदप्रयोज्य विषयता भिन्नत्वं पुगन्तलघुपदस्य च इत्येतत् शास्त्रीय इक् पदप्रयोज्य विषयता भिन्नत्वम् अथ च उपधायाश्च इति सूत्रघटक री पदप्रयोज्य विषयता भिन्नत्वं शाब्दबोधीय विषयतायां दातव्यम्। एवं खलु इति ग्रन्थकारस्य आशयः वर्तते। तथा सति इदानीम् अन्यतरत्वं व्यापकतावच्छेदकं न भवति, अन्यतमत्वम् एव व्यापकतावच्छेदकं भवति। एवञ्च अन्यतमत्वावच्छिन्न व्यापकतावत् शाब्दबोधीय विषयताकशास्त्राणाम् उपधायाश्च पुगन्तलघुपदस्य च मृजेर्वृद्धि इति त्रयाणां बाधः भवति इति ग्रन्थकारस्य आशयः। एवं खलु। तत्र भिन्नत्वनिवेशे कथं बाधः भवति इति भवता ज्ञातव्यं वर्तते। सैकत् जी, भवता किं ज्ञातव्यमस्ति? नावगतम्? इदानीं परत्वात् बाध्यबाधक भावः भवति अयं पक्षः मास्तु, यतोहि अयं पक्षः ग्रन्थे न लिखितः वर्तते। परत्वात् अपि बाधः कर्तुं शक्यते। तत्र पश्चात् चिन्तयिष्यामः। यदा विषयता भिन्नत्व निवेशः कृतः तस्मिन् पक्षे बाध्यबाधक भावः कथं भवति?
तर्हि सः पक्षः अवगतः न वा? न अवगतः, अस्तु बोधयामि। स्पष्टतया वक्तव्यं, चिन्ता नास्ति, कालः वर्तते, अपवादपदार्थः नूनं मया समापयिष्यते, अतः चिन्ता मास्तु। एवम्। अत्र इतः पूर्वं सः पक्षः इतः पूर्वं वर्तते, केवलम् अत्र स्वव्यापकत्व एवञ्च स्वभिन्नत्व। तर्हि इदम् अपसार्य अत्र क्लेशः कुत्र अस्ति? क्लेशः केवलं वारणे न क्लेशः, अपि तु समन्वये क्लेशः। क्लेशः कुत्र अस्ति इति दोषवारणे न क्लेशः भवति। यदा एकत्र लक्षणसमन्वयः क्रियते, अपवादपदार्थस्य समन्वयः क्रियते, तदानीम् अस्ति क्लेशः। तद् वदामि इदानीम्। अतः इदं सावधानतया शृण्वन्तु। न अवगच्छन्ति चेत् नूनं प्रष्टव्यं, चिन्ता न करणीया। अत्र स्वघटक पद प्रयोज्य विषयता विशिष्ट धर्मावच्छिन्न व्यापकतावद् विषयताक शास्त्रस्य स्वेन बाधः। एवं खलु? वैशिष्ट्य नियामकौ द्वौ संबन्धौ स्तः, स्वव्यापकत्व स्वव्यापकतावच्छेदक अव्यापकत्व। एवं खलु? स्वव्यापकतावच्छेदका व्यापकत्व इत्यस्य कः अर्थः कृतः?
स्वव्यापकतावच्छेदक विशिष्ट भिन्नत्वम वैशिष्ट्यंच स्वव्यापकत्व स्वभिन्नत्व इत्युभय संबंधेन। इदानीम् अस्य द्वितीय संबंधस्य अयमर्थः किमर्थं कृतः? असंभववारणाय। यदि न स्यात् तर्हि क्वचिदपि समन्वयः न भवति स्म। यतोहि स्वस्मिन् स्वव्यापकत्वम् आदाय स्वव्यापकतावच्छेदक व्यापकत्वमेव तद् व्यक्तित्वे अस्ति, अव्यापकत्वं न वर्तते इति कृत्वा असंभवस्य। एवं खलु अपवाद पदार्थस्य क्वचिदपि समन्वयः न भवितुं शक्नुयात्। तदर्थं द्वितीय संबंधस्य अर्थः कृतः स्वव्यापकतावच्छेदक विशिष्ट भिन्नत्वम्। तत्र वैशिष्ट्यञ्च स्वव्यापकत्व स्वभिन्नत्व इत्युभय संबन्धेन अस्ति खलु। इदानीम् एतत् मनसि स्थापनीयम्। एतत् मनसि स्थापनीयं वर्तते। अत्र स्वघटका पदप्रयोज्य विषयता विशिष्ट धर्मावच्छिन्न व्यापकतावद् विषयताक शास्त्रस्य स्वेन बाधः। तथा सति इरराम अपवादः इति ग्रन्थासंगतिस्य। यतोहि उर्रिति इति शास्त्रम् उपधायाश्च पुगन्तलघुपधस्य च मृजेर वृद्धि इति शास्त्रत्रयस्यापि बाधकं भवति। उर्रित इति शास्त्रम् तत्र यथा व्यापकतावच्छेदकम् अन्यतमत्वं भवति तद्वत् व्यापकतावच्छेदकम् अन्यतरत्वं वर्तते। अस्ति न वा? कुत्र? यत्र यत्र उर्रित इत्येतत् शास्त्रघटक रीपद प्रयुज्य उर्रित इति शास्त्रघटक रीपद प्रयुज्य शाब्दबोधीय विषयता वर्तते। तत्र उपधायाश्च पुगन्तलघुपधस्य च इत्येतत् सूत्रघटक रीपद प्रयोज्य विषयता अथ च पुगन्तलघुपधस्य च इति सूत्रघटक इक् पद प्रयोज्य विषयता विषयतयोर्मध्ये अन्यतर विषयता अस्त्येव। अन्यतर विषयता अस्ति न वा? यथा अन्यतम विषयता व्यापिका भवति तद्वत् अन्यतर विषयतापि व्यापिका भवत्येव। अन्यतर इत्युक्ते शास्त्रद्वय घटक पद प्रयोज्य शाब्दबोधीय विषयता। एवं खलु अन्यतरत्वेन रूपेण उर्रित इति सूत्र घटक रीपद प्रयोज्य शाब्दबोधीय विषयतायाः व्यापिका भवत्येव। यत्र यत्र उर्रित इति शास्त्रस्य विषयता वर्तते, प्राप्तिः अस्ति, तत्र सर्वत्रापि उपधायाश्च पुगन्तलघुपधस्य च मृजेर वृद्धि इति शास्त्राणां मध्ये कस्यचित् अन्यतम शास्त्रस्य प्राप्तिः अस्ति। अतएव अन्यतमत्वेन रूपेण सूत्रत्रयजन्य शाब्दबोधीय विषयता व्यापिका भवति। एवं खलु किन्तु अन्यतरत्वेन रूपेणापि उर्रित इति सूत्र घटक रीपद प्रयोज्य शाब्दबोधीय विषयतायाः उपधायाश्च पुगन्तलघुपधस्य च इत्येतत् सूत्रद्वय घटक पद प्रयोज्य शाब्दबोधीय विषयता अन्यतरत्वेन रूपेण व्यापिका अस्ति न वा? न अवगतम्? कुत्र? न पुगन्तलघुपधस्य च मृजेर वृद्धि इति उभयं शास्त्रं गृह्यता। द्विधा विकल्पः कर्तुं शक्यते। त्रीणि शास्त्राणि वर्तन्ते। अन्यतरत्वं यदि भवेत् तदा उपधायाश्च पुगन्तलघुपधस्य च इति शास्त्रद्वय प्रयोज्य इति शास्त्रद्वय घटक पद प्रयोज्य शाब्दबोधीय विषयता अन्यतरत्वेन रूपेण। यदि त्रीणि शास्त्राणि गृह्यन्ते चेत् अन्यतमत्वं भवति। इदानीम् अथवा उपधायाश्च मृजेर्वृद्धि इति सूत्रघटक पद प्रयोज्य
शाब्दबोधीय विषयता अन्यतरत्वेन रूपेण उर्रित इति सूत्रजन्य शाब्दबोधीय विषयतायाः व्यापिका भवति न वा? भवति खलु? विकल्पः कर्तुं शक्यते। उभयं शास्त्रं किमपि गृह्यताम्, तत्र विकल्प भवतां स्वातन्त्र्यं वर्तते। उपधायाश्च पुगन्तलघुपदस्य च, उपधायाश्च मृजेर्वृद्धि, मृजेर्वृद्धि पुगन्तलघुपदस्य च। एवं कृत्वा यदा उभयशास्त्रं गृह्यते तदा अन्यतर विषयता तु भवत्येव खलु। अतः यथा व्यापकतावच्छेदकम् अन्यतमत्वं भवति तद्वत् व्यापकतावच्छेदकम् अन्यतरत्वमपि भवत्येव। एवं खलु? तर्हि अत्र स्वव्यापकतावच्छेदकपदेन अन्यतरत्वं गृहीतम्। स्वव्यापकतावच्छेदकम् अन्यतरत्वम्, एवं खलु? तर्हि अत्र स्वघटकपद प्रयोज्य विषयता वैशिष्ट्यं धर्मे वक्तव्यम्। तर्हि अत्र अन्यतम धर्मः विषयता विशिष्टो न भवति। अन्यतमत्व रूपः धर्मः विषयता विशिष्टो न भवति। यतोहि स्वव्यापकत्वं तु वर्तते, किन्तु स्वव्यापकतावच्छेदक अव्यापकत्वं नास्ति। यतोहि अन्यतरत्व व्यापकत्वमेव अन्यतमत्वे वर्तते, अस्ति न वा? अतः अत्र अन्यतमत्वावच्छिन्न व्यापकतावत् शाब्दबोधीय विषयताकस्य शास्त्रत्रयस्य बाधः न स्यात्। एवं खलु? अत्र अन्यतरत्वावच्छिन्न व्यापकतावत् विषयताक शास्त्रस्य बाधः कर्तुं शक्यते। कुतः? सामान्यतया समन्वयः भवति। व्यापकतावच्छेदकं किमस्ति? अन्यतरत्वमपि अस्ति, अन्यतमत्वमपि अस्ति। अत्र व्यापकतावच्छेदकपदेन अन्यतमत्वं गृहीतम्। एवञ्च व्यापकतावच्छेदकम् अन्यतमत्वम्, एवं खलु? तद् अव्यापकत्वम् अन्यतरत्वे अस्ति न वा? अस्ति। तर्हि स्वव्यापकतावच्छेदकत्व स्वव्यापकतावच्छेदकाव्यापकत्व इत्युभय संबंधेन व्यापकता स्वघटकपद प्रयोज्य विषयता विशिष्टः धर्मः अन्यतरत्व रूपो धर्मः तद्धर्मावच्छिन्न व्यापकतावत् विषयताक शास्त्रस्य द्वयोः बाधः भविष्यति। यदा उपधायाश्च पुगन्तलघुपदस्य च इत्यनयोः बाधः तदा मृजेर्वृद्धि इति सूत्रं त्यक्तं भवति। तदा तत्र दोषः उद्भावनीयः। यदा उभयशास्त्रेण उपधायाश्च मृजेर्वृद्धि इति शास्त्रं गृहीतं तदा पुगन्तलघुपदस्य च इति शास्त्रस्य त्यागः भवति। यदा पुगन्तलघुपदस्य च मृजेर्वृद्धि इति उभयशास्त्रं गृहीतं तदा उपधायाश्च इति शास्त्रस्य, तर्हि पर्यायेन अचीकृतत् अविवृतत् अमीमृजत् इति पर्यायेन दोषः लक्ष्येषु स्यात्। एवं खलु? एतत् दोषवारणाय एतैः किं कृतं? यत् व्यापकतावच्छेदकपदेन पुगन्तलघुपदस्य च उपधायाश्च इति सूत्रद्वय घटक पद प्रयोज्य शाब्दबोधीय विषयता वृत्ति यह धर्मः अन्यतरत्व रूपो धर्मः तद भिन्न एव धर्मः। धन्यवाद। तद भिन्न एव धर्मः अत्र विवक्षितः वर्तते। केन? व्यापकतावच्छेदक पदेन। कः धर्मः विवक्षितः वर्तते? पुगन्तलघुपदस्य च उपधायाश्च इति सूत्रद्वय घटक रीपद प्रयोज्य विषयता अथ च इक पद प्रयोज्य विषयता द्वय वृत्ति अन्यतरत्व भिन्नः व्यापकतावच्छेदकः धर्मः विवक्षितो वर्तते। तर्हि अत्र व्यापकतावच्छेदकपदेन अन्यतरत्वम् अत्र प्रथम संबंधे
व्यापकतावत् पूर्वं किं भवति स्म, व्यापकतावच्छेदक पदेन अन्यतरत्वं गृह्यते स्म, एवं खलु। तर्हि व्यापक स्वव्यापकतावच्छेदकम् अन्यतरत्वं तद् व्यापकत्वमेव अन्यतमत्वे भवति स्म, एवं खलु। तदा दोषः। किन्तु अत्र स्वव्यापकतावच्छेदक पदेन अन्यतरत्वम् इदानीं ग्रहीतुं न शक्यते, एवं खलु। तर्हि स्वव्यापकतावच्छेदकं किं ग्राह्यम्, एकमेव अवशिष्टमस्ति। द्वौ एव धर्मौ आस्ताम्, अन्यतरत्वम् अन्यतमत्वम्। इदानीम् अन्यतरत्वं ग्रहीतुं न शक्यते। कुतः? व्यापकतावच्छेदक पदार्थे संकोचः कृतः। व्यापकतावच्छेदकः वच्छेदक धर्मः कः ग्राह्यः? पुगन्त लघुपधस्य च उपधायाश्च इति सूत्रद्वय घटक पद प्रयोज्य विषयता आवृत्ति धर्मः, एवं खलु। तर्हि अन्यतरत्वं सूत्रद्वय घटक पद प्रयोज्य विषयता वृत्ति एव अस्ति, तद् भिन्नः धर्मः न वर्तते इति कृत्वा अन्यतरत्वं व्यापकतावच्छेदक पदेन न ग्राह्यम्। तर्हि किं ग्राह्यम्? अन्यतमत्वं। तर्हि स्वव्यापकतावच्छेदकम् अन्यतमत्वम् इति प्रथम संबंधेन विषयता वैशिष्ट्यम् अन्यतमत्व धर्मे गतं न वा? द्वितीयः संबंधः वर्तते स्वव्यापकतावच्छेदका व्यापकत्व। स्वव्यापकतावच्छेदकम् अन्यतमत्वं तद् अव्यापकत्वम् अन्यतमत्वे अस्ति इति कृत्वा अन्यतमत्वावच्छिन्न व्यापकतावत् विषयताक शास्त्रत्रयस्य बाधः भवति। अवगतम्? किं किम्? इदानीम् अन्यतमत्वस्य अव्यापकः अन्यतमत्वं भवति इति मनसि स्थापयन्तु। द्वितीयः सम्बन्धः गतः न वा? कथं गतः? स्वव्यापकतावच्छेदकाव्यापकत्वं। स्वव्यापकतावच्छेदकम् अन्यतमत्वं तद् अव्यापकत्वम् अन्यतमत्वे अस्ति अस्ति इति मनसि धरन्तु। स्वव्यापकतावच्छेदकम् अन्यतमत्वं तद् अव्यापकत्वम् अन्यतमत्वे वर्तते इति एतेषाम् अभिप्रायः। किन्तु कदा क्लेशः अनुभूयते? यदा द्वितीय संबंधस्य अयम् अर्थः कृतः, स्वव्यापकतावच्छेदक विशिष्ट भिन्नत्वम् इति द्वितीय संबंधस्य अर्थः कृतः। इदानीं लक्षण समन्वयः करणीयः, एवं खलु। तर्हि अत्र प्रथम संबंध घटक व्यापकतावच्छेदक पदेन अन्यतरत्वं ग्रहीतुं न शक्यते। तर्हि एतेन इदम् आगतं, शास्त्रत्रयस्य यदा बाधः करणीयः वर्तते चेत् कदापि अन्यतरत्वं व्यापकतावच्छेदक पदेन धर्तुं न शक्यते। किं धर्तव्यम्? अन्यतमत्वमेव धर्तव्यम्। तर्हि अत्र स्वव्यापकतावच्छेदका व्यापकत्वम् इत्यस्य अर्थः स्वव्यापकतावच्छेदक विशिष्ट भिन्नत्वम्। अत्र वैशिष्ट्यं स्वव्यापकत्व स्वभिन्नत्व, एवं खलु। तर्हि अन्यतमत्व व्यापकत्वं यद्यपि अन्यतमत्वे वर्तते स्वस्मिन् स्वव्यापकत्वं, किन्तु स्वभिन्नत्वं नास्ति। तर्हि इदानीम् अन्यतमत्वं व्यापकतावच्छेदकं स्वीकृत्य समन्वयः कथं स्यात् इति प्रश्नः। कदा समन्वयः कर्तुं शक्यते? यदा व्यापकतावच्छेदकम् अन्यतमत्वम्, एवं खलु, तस्य व्यापकः धर्मः भवति एक्स एवं स्वीक्रियताम्। अन्यतमत्वं व्यापकतावच्छेदकम्, तस्य व्यापकं वर्तते एक्स। तर्हि अत्र लिखामः किम्? अन्यतमत्वं तस्य व्यापकः वर्तते एक्स, एवं खलु। तर्हि स्वव्यापकतावच्छेदक विशिष्टः धर्मः भवति एक्स। कथम्? इदानीम् अन्यतमत्वस्य व्यापकः धर्मः कः अस्ति? एक्स। तर्हि स्वव्यापकत्वं कुत्र गच्छति? न आचार्यः, स्वपदेन किं गृहीतं? व्यापकतावच्छेदकम्। तर्हि व्यापकतावच्छेदकं किम् अस्ति?
तद व्यापकत्वं कुत्र गतम्? एक्स इत्यत्र गतम्। एवञ्च स्वभिन्नत्वम् अपि अस्ति न वा? तर्हि अन्यतमत्व व्यापकत्वम् अन्यतमत्व भिन्नत्वं च कुत्रागतम्? तर्हि अत्र स्वव्यापकतावच्छेदक विशिष्ट पदेन कः पदार्थः लब्धः? एक्स पदार्थः। तद् भिन्नत्वं पुनः कुत्र अस्ति? अन्यतमत्वे अस्ति इति कृत्वा लक्षण समन्वयः भवितुं शक्नोति, किन्तु इदानीम् एक्स पदार्थः न ज्ञातः। कः? न न न न न तद्व्यक्तित्वम् अन्यतरत्वम् अन्यतमत्वं तथा अग्रे किमपि न भव न तदेव अहं केवलं भवतां ज्ञानार्थम् एवं वदामि। यदि एवं अनुमन्यता अन्यतमत्व व्यापको धर्मः वर्तते एक्स एवं खलु, तर्हि स्वव्यापकत्वं तत्र गच्छति न वा? स्वभिन्नत्वं गच्छति न वा? तर्हि व्यापकता स्वव्यापकत्व स्वभिन्नत्व इत्युभय संबंधेन व्यापकतावच्छेदक विशिष्टः कः जातः? तद् भिन्नत्वं कुत्र अस्ति? अन्यतमत्वे वर्तते। अतः तत्र स्वघटक पद प्रयोज्य विषयता विशिष्टः धर्मः अन्यतमत्वं भवति। तद्धर्मावच्छिन्न व्यापकतावत् विषयताक शास्त्र त्रयस्य बाधा भविष्यति। किन्तु अत्र समन्वय काले एक्स पदार्थः कः इति प्रश्नः। अत्र तु सामान्यतया स्वव्यापकतावच्छेदका व्यापकत्वम् अन्यतमत्वे अस्ति इति कृत्वा वयं वदामः, किन्तु यदा तस्य अर्थः एवं क्रियते स्वव्यापकतावच्छेदक विशिष्ट भिन्नत्वं वैशिष्ट्यञ्च स्वव्यापकत्वं स्वव्यापकत्व स्वभिन्नत्व इत्युभय संबंधेन तदा क्लेशः भवति। एवं खलु? तर्हि अत्र क्लेशः अनुभूतः। इदानीं समन्वयात् पूर्वम् एकं ज्ञापयितुम् इच्छामि। शाब्दबोधः एकः अनुभवः वर्तते। अनुभवः इत्युक्ते ज्ञानं। ज्ञानं चतुर्विधं भवति। प्रत्यक्षम् अनुमितिः उपमितिः शाब्दबोधः। ज्ञानस्य चातुर्विध्यं वर्तते। प्रथमं ज्ञानं प्रत्यक्षं, द्वितीयम् अनुमितिः, तृतीयम् उपमितिः, चतुर्थं शाब्दबोध। ज्ञानम् इत्युक्ते अनुभवः। अत्र प्रमात्मकं ज्ञानम् अपेक्षते। तर्हि अनुभवः अपि चतुर्विधः, प्रमापि चतुर्विधा। प्रमा इत्युक्ते प्रत्यक्ष प्रमा, अनुमिति प्रमा, उपमिति प्रमा, शाब्द प्रमा। तर्हि प्रमा अनुभवः इति पर्यायवाचिनौ इमौ शब्दौ स्तः। एवं खलु? तर्हि ज्ञानं कतिविधं भवति? ज्ञानम् इत्युक्ते अनुभवात्मकं ज्ञानं, स्मरणात्मकं ज्ञानं न ग्राह्यम्। अनुभवात्मकं ज्ञानं कतिविधं भवति? चतुर्विधं। तर्हि ज्ञानत्वं व्यापक धर्मः भवति, शाब्दबोधत्वं व्याप्य धर्मः। शाब्दबोधत्वं तु केवलं शाब्दबोध रूप ज्ञाने एव भविष्यति, किन्तु ज्ञानत्वं कुत्र कुत्र अस्ति? अत्र पश्यन्तु। यदि ज्ञानं चतुर्विधम् अस्ति, प्रत्यक्षम्, अनुमानम्, उपमितिः, शाब्दबोधः। प्रत्यक्षम्, अनुमितिः, उपमितिः, शाब्दबोधः। एवं खलु? तर्हि अत्र शाब्दबोधत्वं केवलम् अत्रैव वर्तते। एवं खलु? किन्तु ज्ञानत्वम् अत्रापि अस्ति, अत्रापि अस्ति, अत्रापि अस्ति, अत्रापि अस्ति। तर्हि ज्ञानत्वम् अर्थात् अनुभवत्वम् अथवा प्रमात्वं व्यापक धर्मः भवति। तस्य व्याप्य धर्मः कः वर्तते? प्रत्यक्षत्वम्, अनुमितित्वम्, उपमितित्वम्, शाब्दबोधत्वम्। एवं खलु? इदम् अवगतम्? अत्र ज्ञानं सविषयकं भवति। ज्ञानं किं भवति? सविषयकं भवति। तर्हि शाब्दबोधः अपि ज्ञानं वर्तते न वा? शाब्दबोधः ज्ञानम् अस्ति न वा? अस्ति।
तर्हि शाब्द बोधस्यापि कश्चन विषयः स्यात्। यद विषयकः शाब्द बोधः भवति सः शाब्द बोधस्य विषयः कथ्यते। तर्हि घट विषयकः यदि शाब्द बोधः जातः चेत् शाब्द बोधस्य विषयता कुत्र अस्ति? घटे। एवं खलु? घट पट मठ विषयक यदि शाब्द बोधः जातः तर्हि शाब्द बोधस्य विषयता कुत्र अस्ति? मठादिषु। तर्हि घट पट मठ विषयता वृत्ति अन्यतमत्वम् अस्ति न वा? शाब्द बोधीय विषयता वृत्ति अन्यतमत्वम् अस्ति न वा? यदा घट पट मठ विषयकः शाब्द बोधः जातः तदा शाब्द बोधीय विषयता कुत्र अस्ति? घट पट मठे। इदानीं घट पट मठ निष्ठा या शाब्द बोधीय विषयता तद्वृत्ति अन्यतमत्वं ग्रहीतुं शक्यते न वा? शक्यते। तर्हि शाब्द बोधीय विषयता वृत्ति अन्यतमत्वम् अत्र व्यापकतावच्छेदकम् अस्ति अस्माकम् अपवादपदार्थे। किन्तु शाब्द बोधीय विषयता वृत्ति अन्यतमत्वस्य व्यापकः धर्मः भवति ज्ञानीय विषयता वृत्ति तद्व्यक्तित्वम्। ज्ञानम् इत्युक्ते इदं चतुर्विधं ज्ञानम्। अत्र अस्ति शाब्दबोधः। पश्यन्तु, शाब्दबोधः यदि घट पट मठ विषयकः शाब्दबोधः जातः तर्हि शाब्दबोधीय विषयता घट पट मठ निष्ठा एतादृश विषयता वृत्ति अन्यतमत्वं कुत्र कुत्र अस्ति? अस्यां विषयतायाम् अस्यां विषयतायाम् अस्यां विषयतायाम्। एवं खलु? किन्तु ज्ञानम् इत्युक्ते चतुर्विधम्। तर्हि ज्ञान विषयः यदि घट विषयकं प्रत्यक्षं जातं चेत् ज्ञान विषयता कुत्र अस्ति? घटे। यदि घट विषयणी अनुमितिः जाता चेत् अनुमिति विषयता कुत्र अस्ति? घटे। पट विषयणी उपमितिः जाता चेत् उपमिति विषयता कुत्र अस्ति? पटे। एवं खलु? तर्हि शाब्दबोधीय विषयता केवलं शाब्दबोध विषये एव तिष्ठति। शाब्दबोध विषयतायाम् एव अन्यतमत्वं स्यात्। किन्तु ज्ञान विषयता अथवा अनुभव विषयता कुत्र कुत्र तिष्ठति? प्रत्यक्ष विषये, अनुमिति विषये, उपमिति विषये, शाब्द बोध विषये ज्ञान विषयता अस्ति न वा? तर्हि ज्ञान विषयता वृत्ति तद व्यक्तित्वम्। शाब्द बोधीय विषयता वृत्ति अन्यतमत्वस्य व्यापकं भवति व्याप्यं वा? कुतः? यत्र यत्र शाब्दबोधीय विषयता वृत्ति अन्यतमत्वं वर्तते तत्र तत्र ज्ञानीय अथवा अनुभवीय विषयता वृत्ति तद्व्यक्तित्वम् अस्ति। अत्र पश्यन्तु, शाब्दबोधीय विषयता वृत्ति अन्यतमत्वं कुत्र कुत्र अस्ति? घटे। घटनिष्ठ विषयतायां, पटनिष्ठ विषयतायां, मठनिष्ठ विषयतायाम् अन्यतमत्वम् अस्ति न वा? तर्हि तत्र ज्ञानीय तद्व्यक्तित्वम् अस्ति न वा? तस्यां विषयतायां ज्ञानीय विषयता वृत्ति तद्व्यक्तित्वम् अस्ति न वा? अस्ति। तर्हि तद्व्यक्तित्वम् अत्रापि अस्ति, पुनः उपमिति विषय निष्ठ विषयतायामपि तद्व्यक्तित्वं वर्तते, अनुमिति विषय निष्ठ विषयतायामपि तद्व्यक्तित्वम् अस्ति, प्रत्यक्ष विषय निष्ठ विषयतायामपि तद्व्यक्तित्वं वर्तते। तर्हि तद्व्यक्तित्वं चतुर्विध ज्ञान विषयता, चतुर्विध ज्ञान विषय निष्ठ विषयतायां तद्व्यक्तित्वम् अस्ति। अन्यतमत्वं तु शाब्द बोधीय विषयता वृत्ति एव वर्तते। एवं खलु? तर्हि इदानीं शाब्द बोधीय विषयता वृत्ति अन्यतमत्वस्य व्यापकः धर्मः कः जातः?
तद व्यक्तित्वम तर्हि अत्र स्वव्यापकतावच्छेदक विशिष्ट भिन्नत्वम। अत्र प्रथम संबंधः वर्तते स्वव्यापकत्वम। स्वपदेन शाब्दबोधीय विषयता वृत्ति अन्यतमत्वं गृहीतम्। यतोहि प्रथम संबंधे स्वव्यापकतावच्छेदक शब्देन अन्यतमत्वं गृहीतं वर्तते, अतः अत्रापि स्वपदेन अन्यतमत्वं गृहीतं। तद्व्यापकत्वं ज्ञानीय विषयता वृत्ति तद व्यक्तित्वे अस्ति न वा? अस्ति खलु? अस्ति। तर्हि प्रथम संबंधेन अन्यतमत्व विशिष्टः धर्मः कः जातः? ज्ञानीय विषयता वृत्ति तद व्यक्तित्वम् एवं वक्तव्यम्। स्वव्यापकत्व संबंधेन अन्यतमत्व विशिष्टः धर्मः कः जातः? ज्ञानीय विषयता वृत्ति तद व्यक्तित्वम्। शाब्दबोधीय विषयता वृत्ति अन्यतमत्व व्यापकत्वं ज्ञानीय विषयता वृत्ति तद व्यक्तित्वे वर्तते। अस्ति न वा? एवञ्च स्वभिन्नत्वमपि अस्ति न वा? यतोहि अन्यतमत्व शाब्दबोधीय विषयता वृत्ति अन्यतमत्व भिन्नत्वं ज्ञानीय विषयता वृत्ति तद व्यक्तित्वे वर्तते। तर्हि स्वव्यापकत्व स्वभिन्नत्व इत्युभय संबंधेन स्वव्यापकतावच्छेदक विशिष्टः एक्स इत्यस्य स्थाने कः धर्मः लब्धः? तद व्यक्तित्वम् एक्स इत्यस्य स्थाने लब्धः। तद भिन्नत्वम् अन्यतमत्वे अस्ति न वा? अस्ति इति कृत्वा लक्षण समन्वयः भवति। एवं खलु? इदानीम् अत्र लक्षण समन्वयाय प्रमेयत्वमपि अन्यतमत्व व्यापकं भवितुम् अर्हति। प्रमेयत्वं तु सर्वासु प्रमासु वर्तते खलु? इत्युक्ते सर्वेषु प्रमा विषयेषु प्रमेयत्वम् अस्ति। प्रमेयत्वं केवलान्वयि, अन्यतमत्वं तु केवलम् अन्यतम पदार्थे एव अस्ति, किन्तु प्रमेयत्वं सर्वेषु पदार्थेषु वर्तते। तर्हि अन्यतमत्व व्यापकत्वं कुत्र भवति? प्रमेयत्वे। तद भिन्नत्वमपि प्रमेयत्वे भवति। तर्हि प्रमेयत्वम् अन्यतमत्व विशिष्टः धर्मः तद भिन्नत्वम् अन्यतमत्वे आयाति इति कृत्वा अत्र लक्षण समन्वयः भवति। अत्र न दोषः। किन्तु यदा यचिभम् इत्यनेन सुप्तिङन्तं पदं स्वादिषु सर्वनामस्थानेषु इत्यनयोः बाधः करणीयः वर्तते, तदानीं स्वाश्रय विषयता अव्याप्य विषयता अवृत्तित्वं वक्तव्यम्। स्वाश्रय विषयता अव्याप्य विषयता अवृत्तित्वं वक्तव्यं। कुत्र? अवच्छेदकता स्वव्यापकतावच्छेदक विशिष्टे अवृत्तित्वं वक्तव्यं। यतोहि तत्र स्वव्यापकतावच्छेदक वैशिष्ट्य नियामकः त्रयः संबन्धः वर्तते। स्वव्यापकत्व, स्वभिन्नत्व, स्वाश्रय विषयता अवृत्तित्वम् इति तृतीयः संबन्धः अस्ति खलु? तदानीमपि अत्र समन्वयः अपेक्षते। यदा परिष्कारः क्रियते तदानीमपि अत्र समन्वयः अपेक्षते न वा? तर्हि तद व्यक्तित्वावच्छिन्न विषयताश्रय तद व्यक्तित्वावच्छिन्न तद व्यक्तित्वाश्रय विषयता अव्याप्य विषयता अवृत्तित्वं प्रमेयत्वे न वक्तुं शक्यते। अब प्रमेयत्वस्य अवृत्तित्वं कदा स्यात्? यदा कस्याञ्चित् विषयतायां प्रमेयत्वं वृत्ति न स्यात् तदा। किन्तु प्रमेयत्वं तु सर्वत्र वृत्ति एव अस्ति। अतः प्रमेयत्वं विहाय अत्र ज्ञानीय विषयता वृत्ति तद व्यक्तित्वम् अयं धर्मः मया गृहीतः। एवं खलु? अन्यथा अत्र समन्वयार्थं तु यत्र व्यापक पदेन कश्चन धर्मः न लभ्यते तत्र टेक्निक् अस्ति। प्रमेयत्वं, वाच्यत्वं, ज्ञेयत्वं सर्वस्यापि धर्मस्य अयं धर्मः व्यापकः भवति। अतः भवतां पार्श्वे अस्ति टेक्निक्। यदि कोऽपि धर्मः व्यापकतया न लभ्यते चेत् प्रमेयत्वं,
गृह्णन्तु भवति किन्तु अत्र प्रमेय अन्यतमत्व व्यापकः धर्मः प्रमेयत्वं तद्गृहीत्वा लक्षण समन्वयः भवति तदा अग्रे क्लेशः स्यात् यदा द्वितीयः सम्बन्धः स्वाश्रय विषयता व्याप्य विषयता वृत्तित्व रूपः संबंधः यदा निवेशयिष्यते तदा क्लेशः स्यात् इति कृत्वा इदानीं अन्यतमत्व व्यापकत्व धर्मेण कः धर्मः गृहीतः वृत्ति तद्व्यक्तित्वं भवति अयं धर्मः अन्यतमत्व व्यापकः तत्र ज्ञानीय विषयता यदि तादृश तादृश तद्व्यक्तित्वे अवृत्तित्वं कथं भवति इति तत्र चिन्तयिष्यामः किन्तु अत्र तु अत्र समन्वयः भवति भवति न वा तर्हि इरराम अपवादः उर्रित इति शास्त्रं जातम् अत्र इदानीं क्लेशः स्पष्टता वर्तते न वा आचार्यः अस्ति चेत् वदन्तु चिन्ता किन्तु व्यापकतावच्छेदक पदेन शास्त्रद्वय घटक पद प्रयोज्य शाब्दबोधीय विषयता वृत्ति अन्यतरत्व भिन्न एव ग्राह्य तत्र किमपि प्रमाणं न भवति प्रमाणं भवति वा किमर्थं ग्राह्यः राजाज्ञा तु नास्ति व्यापकतावच्छेदक पदेन अन्यतमत्वमेव ग्राह्यम् अन्यतरत्वं न ग्राह्यम् यदि व्यापक वृत्ति धर्मः अन्यतरत्वं भवति चेत् अन्यतरत्वं व्यापकतावच्छेदकं कुतो न स्यात् अवश्यं स्यादेव तथा च अन्यतरत्व व्यापकत्व अन्यतरत्व भिन्नत्वं अन्यतमत्वे भवति अतः व्यापकतावच्छेदक विशिष्टः अन्यतमत्वं तद्भिन्नत्वं अन्यतरत्वे एव वर्तते इति कृत्वा अन्यतरत्वावच्छिन्न व्यापकतावत् विषयताक शास्त्रयोरेव बाधः स्यात् एकस्य शास्त्रस्य त्यागः स्यादेव तत्र समाधानं दत्तम् अस्तु इदानीम् उपधायाश्च पुगन्त लघुपधस्य च इत्यनयोः शास्त्रयोः अपवादत्वात् बाधः भवतु मृजेर वृद्धि इत्यस्य तु परत्वात् बाधः उर्रित् इति सूत्रं भविष्यति बाधकः भविष्यति तथा सति अमी मृजत् इत्यत्र मृजेर वृद्धि इति सूत्रेण वृद्धि प्रसंगः न वर्तते एवं खलु अत्र उर्रित इति शास्त्रं परत्वात् मृजेर वृद्धि इति शास्त्रं बाधते तदा परत्वात् बाधकत्वं वक्तव्यम् एवञ्च मूल ग्रन्थे इरराम अपवादः इत्यत्र अपवाद शब्दस्य प्रयोगः वर्तते तेन किं प्रतिभाति इर् अर् आर् इत्येतेषां त्रयाणामपि अपवाद शास्त्रं वर्तते उर्रित् इति शास्त्रं तर्हि अत्र तु त्रयाणां द्वयोः एव अपवाद शास्त्रं भवति उर्रित् इति शास्त्रं त्रयाणां तु न भवति तर्हि मूलग्रन्था संगतिः स्यात् तर्हि उच्यते मूलग्रन्थासंगतिः न वर्तते मूलग्रन्थे अपवाद शब्दः बाधकपरः अतएव येन नाप्राप्ते यो विधि आरभ्यते सः अपवादः तस्य उत्सर्गस्य बाधकः एवं खलु तर्हि अपवाद बाधकत्वं व्यापक धर्मः अपवादत्वं व्याप्य धर्मः परत्वात् यत्किंचित् शास्त्रं बाधित्वा यत् शास्त्रं प्रवर्तते तदपि बाधक शास्त्रं भवति अपवादत्वात् किमपि शास्त्रं बाधित्वा यत् शास्त्रं प्रवर्तते तदपि शास्त्रं बाधक शास्त्रं भवति एवञ्च बाधकत्वं व्यापक धर्मः एवञ्च अपवादत्वं व्याप्य धर्मः अतः बाधक शब्दः अपवाद शब्दः मूल ग्रन्थे इरराम अपवादः इति सिद्धांत कौमुदी ग्रन्थे बाधकपरः वर्तते एवञ्च क्वचित् द्वयोः उर्रित् इति शास्त्रम् अपवादत्वात् बाधकम् एवञ्च मृजेर वृद्धि इति शास्त्रं परत्वात् बाधकं भवति तथा सति इदानीम् व्यापकता अवच्छेदक पदार्थे तादृश विषयता द्वय वृत्ति अन्यतरत्व भिन्नत्वं न निवेशनीयं भवति एवं खलु इति कृत्वा अत्र समन्वयः एवञ्च यः क्लेशः आसीत् तस्य
क्लेशस्य परिहारश्च भवति। किन्तु एवं उच्यमाने यचिभम इति शास्त्रेण सुप्तिङन्तं पदं स्वादिस्व सर्वनाम स्थानेषु इत्यनयोः शास्त्रयोः पाणिपिल। जलं पिबतु। किं किम् अन्यतरत्वमपि व्यापकतावच्छेदकं भवतु। अन्यतरत्वं व्यापकतावच्छेदकं भवति स्म तदा किं दोषः कथम् आसीत्? द्वयोः शास्त्रयोरेव बाधः, द्वयोः शास्त्रयोः अपवादत्वात् बाधः भवति खलु। मृजेर वृद्धि इत्यस्य तु परत्वात् बाधः भविष्यति, एवं खलु। तर्हि अत्र व्यापकतावच्छेदक पदार्थे उपधायाश्च इति सूत्र घटक री पद प्रयोज्य विषयता पुगंत लघुपधस्य च इति सूत्र घटक इक पद प्रयोज्य विषयता एतद् विषयता द्वय वृत्ति अन्यतरत्व भिन्नत्वं व्यापकतावच्छेदके न दातव्यं भवति। तदा तु बाधा भवत्, तदा तु बाधा नूनं भविष्यत्येव। त्रयाणामपि बाधः। यः प्रतिवादी आसीत् स किं वदति स्म? त्रयाणां बाधः अपेक्ष्यते किन्तु द्वयोः बाधः। सिद्धान्तिनां तु अन्यतमत्वेन व्यापकत्वमादाय बाधः इष्यते एव, एवं खलु। तर्हि अन्यतमत्वावच्छिन्न व्यापकता यदि गृह्यते तदा त्रयाणां बाधः भवति चेत् इष्टापत्तिः। प्रतिवादी तु एवं चिन्तयति स्म त्रयाणां बाधः न भवेत्, द्वयोः शास्त्रयोः एव बाधः। तथा सति अमी मृजत इत्यादि स्थले मृजेर वृद्धि इति सूत्रेण वृद्धि प्रसंग एव स्यात्, एवं खलु। अतः दोषवारणाय एतैः भूतिकारैः व्यापकतावच्छेदक पदार्थे विषयता तादृश पुगंत लघुपदस्य च उपधायाश्च इति सूत्र घटक री पद प्रयोज्य इक पद प्रयोज्य शाब्दबोधीय विषयता द्वय वृत्ति अन्यतरत्व भिन्नत्वं विशेषणं दत्तम्। एवञ्च अत्र इदानीम् अन्यतरत्वं व्यापकतावच्छेदकं न भवति। अन्यतमत्वस्यैव स्वीकारः कर्तव्यः। तथा सति अन्यतमत्वावच्छिन्न व्यापकतावत् विषयताक शास्त्रत्रयस्य बाधः भविष्यति। किन्तु अन्यतमत्वं यदा व्यापकतावच्छेदकं स्वीक्रियते तदा समन्वयः कथं स्यात् इति प्रश्नः आसीत्। यतोहि तदानीं तु स्वव्यापकत्वं स्वभिन्नत्वं दातव्यं खलु। स्वस्मिन् स्वव्यापकत्वं भवति चेत् प्रथम सम्बन्धस्य गमनेपि स्वभिन्नत्वं न गच्छति इति कृत्वा समन्वयः कथं स्यात् इति क्लेशः आसीत्। तदर्थं अन्यतमत्व व्यापकत्वं ज्ञानीय विषयता वृत्ति तद्व्यक्तित्वे वर्तते। एवञ्च ज्ञानीय विषयता वृत्ति तद्व्यक्तित्वे शाब्दबोधीय विषयता वृत्ति अन्यतमत्व व्यापकत्वस्य शाब्दबोधीय विषयता वृत्ति अन्यतमत्व भिन्नत्वस्य च सत्वेन अन्यतमत्व विशिष्टः धर्मः भवति। ज्ञानीय विषयता वृत्ति तद्व्यक्तित्वं तद्भिन्नत्वं अन्यतमत्वे आगच्छति इति कृत्वा प्रथम संबंधे अत्र स्वघटक पद प्रयोज्य शाब्दबोधीय विषयता विशिष्टः धर्मः अन्यतमत्व धर्मः भवति, एवं खलु। अतः अन्यतमत्वावच्छिन्न व्यापकतावत् विषयताक शास्त्रस्य बाधः सिद्धः। सैकति क्लेशः अस्ति। एवं प्रमेयत्वस्य अवृत्तित्वं न सम्भवति न। तर्हि अत्र प्रमेयत्वं न गृहीतं खलु व्यापकत्वेन। तद्व्यक्तित्वस्य अवृत्तित्वं कथं सम्भवति? तद् अहं तत्र उपादयिष्यामि। तत्र इदानीं तद्व्यक्तित्वं कुत्र स्थास्यति? तद्व्यक्तौ एव। अपरस्यां व्यक्तौ तद्व्यक्तित्वम् अस्ति। इयं तद्व्यक्तिघटः, अयं तद्व्यक्तिघटः भिन्नः, अयं तद्व्यक्तिघटः भिन्नः। तर्हि एतन्निष्ठं तद्व्यक्तित्वम् अत्र अस्ति, एतन्निष्ठं तद्व्यक्तित्वम् अत्र अस्ति। ज्ञानीय इत्युक्ते अनुभवीय
विषयता वृत्ति तद व्यक्तित्वम इच्छीय विषयता वृत्ति विषयतायां भविष्यति भविष्यत् इच्छापि सविषयिणी भवति न वा तर्हि इच्छायाः विषयता कुत्र भवति इच्छा विषय त इच्छीय विषयतायां ज्ञानीय विषयता वृत्ति तद व्यक्तित्वं भविष्यति न भविष्यति अतः ज्ञानीय विषयता वृत्ति तद व्यक्तित्वस्य अवृत्तित्वं वक्तुं शक्यते किन्तु प्रमेयत्वस्य अवृत्तित्वं ज्ञेयत्वस्य अवृत्तित्वं वक्तुं न शक्यते यतो हि प्रमेयत्वं ज्ञेयत्वं वाच्यत्वम् इमे पदार्थाः केवलान्वयिनः वर्तन्ते केवलान्वयित्वं नाम अत्यन्ता अप्रदेय इत्युक्ते सर्वत्र विद्यमानत्वम् इतोपि सरलतया वक्तव्यं चेत् सर्वत्र विद्यमानत्वं केवलान्वयित्वम् यः धर्मः सर्वत्र तिष्ठति तस्य अत्यन्ताभावः क्वचिदपि न लभ्यते सर्वत्र विद्यमानत्वम् इत्यस्यैव अर्थः अत्यन्ताभावात् प्रतियोगित्वम् क्वचिदपि तस्य अत्यन्ताभावः न लभ्यते इति कृत्वा अत्र प्रमेयत्वस्य अवृत्तित्वम् उत्पादयितुं न शक्यते अत्र तु लक्षण समन्वयः भविष्यति किन्तु अग्रे गत्वा दोषः तस्मात् तद्व्यक्तित्वं गृहीयताम् तत्र कथं लक्षण समन्वयः भवति इति तत्र वक्ष्यामि किं किं ज्ञानीय विषयता वृत्ति धर्मः तद्व्यक्तित्वं स्वीकृतं तत्र अन्यतमत्वं वक्तुं शक्यते वा शक्यते अन्यतरत्वमपि वक्तुं शक्यते यदा चतुर्विधं ज्ञानं भवति खलु यदा प्रत्यक्ष ज्ञानम् अनुमिति ज्ञानं च भवति तदा एतादृश ज्ञान विषयता द्वय वृत्ति अन्यतरत्वं भवितुमर्हति तर्हि इदानीं शाब्दबोधीय विषयता वृत्ति अन्यतरत्वस्य तद्व्यक्तित्वस्य च व्यापकः धर्मः भवति ज्ञानीय विषयता वृत्ति तद्व्यक्तित्वं भवति न वा भवति अस्तु यचिभम इति शास्त्रेण सुप्तिङन्तं पदम् अथ च स्वादिस्व सर्वनाम स्थानेषु इत्यनयोः शास्त्रयोः बाधः अपेक्षितो वर्तते बाध सामान्य चिंता पक्षे बाध सामान्य चिंता इत्युक्ते मद विषये यद् यद् प्राप्तं तत्सर्वं मया बाध्यते इति बाध्य सामान्य चिंता पक्षः मद विषये यद् यद् प्राप्तं तत्सर्वं मया बाध्यते तर्हि यचिभम इति सूत्र विषयतायां यस्य यस्य शास्त्रस्य विषयता वर्तते तत्तद् विषयताक शास्त्रं यचिभम इति शास्त्रेण बाध्यते बाध्य सामान्य चिंता पक्षे बाध्य सामान्य चिंता पक्ष इत्युक्ते मद विषये यद् यद् प्राप्तं तत्सर्वं मया बाध्यते तर्हि यचिभम इति शास्त्रस्य प्राप्ति स्थले यदि स्वादिस्व सर्वनाम स्थानेषु इति शास्त्रस्य प्राप्तिः अस्ति तर्हि तदपि शास्त्रं बाध्यते यचिभम इति शास्त्रेण सुप्तिङन्तं पदम् इत्यस्य प्राप्तिः अस्ति तर्हि तदपि बाध्यते एवं खलु तर्हि तथा सति इदानीं कथं बाध्यबाधक भावः भवति इति उत्तरपदत्वे चापदादि विधौ इति वार्तिकस्य यदा प्रत्याख्यानं क्रियते तदा अहं वक्ष्यामि बाध्यबाधक भावः कथं भवति किन्तु इदानीं यचिभम इति शास्त्रेण उभयोः शास्त्रयोः बाधः इष्टः वर्तते यचिभम इति शास्त्रेण स्वादिस्व सर्वनाम स्थानेषु सुप्तिङन्तं पदम् इत्यनयोः उभयोः शास्त्रयोः बाधः इष्टः वर्तते एवं खलु तर्हि अत्र स्वघटक पद प्रयोज्य विषयता विशिष्टः धर्मः अन्यतरत्व धर्मः वक्तव्यः एवञ्च अन्यतरत्वावच्छिन्न व्यापकतावत् विषयताक शास्त्रयोः स्वादिस्व सर्वनाम स्थानेषु सुप्तिङन्तं पदम् इत्यनयोः बाधः यचिभम इति सूत्रेण भविष्यति इति वक्तव्यमस्ति
तदेव न संभवति। कुतः इति चेत् अत्र यथा अन्यतरत्वं व्यापकतावच्छेदकं भवति तद व्यक्तित्वमपि व्यापकतावच्छेदकं भवति। पूर्वं खलु ज्ञापितवान्, पाठः न चिन्त्यते गृहे, वृद्धिरादैच आद्गुणः इति स्थले अस्माभिः ज्ञापितं खलु, तत्र अन्यतरत्वमपि व्यापकतावच्छेदकं भवति, तद् व्यक्तित्वमपि व्यापकतावच्छेदकं भवति। तर्हि यत्र द्वयोः व्यापकतावच्छेदकत्वं प्राप्तं तत्र व्यापकतावच्छेदकः धर्मः कः लभ्यते? तद् व्यक्तित्वम् एव लभ्यते, अन्यतरत्वं न लभ्यते, न गृह्यते इति न लभ्यते। कुतः न लभ्यते इति चेत् तद् व्यापकतावच्छेदक तद् व्यक्तित्व व्यापकत्वमेव अन्यतरत्वे भवति, अव्यापकत्वं न भवति। एवं खलु? अतः अन्यतरत्व धर्मः अवच्छेदकता विशिष्टः स्वावच्छेदकता विशिष्ट एव अन्यतरत्व धर्मः भवति। तद् भिन्नत्वं तद् व्यक्तित्वे एव भवति, अन्यतरत्वे न भवति। अतः तद् व्यक्तित्वावच्छिन्न व्यापकतावद् विषयताक शास्त्रस्यैव बाधः भवति। तत्र चिन्तितं खलु? अत्रापि सा स्थितिः वर्तते। कुतः? अत्र यद्यपि अन्यतरत्वमपि व्यापकतावच्छेदकं वर्तते, किन्तु यत्र यत्र यचिभम् इति सूत्रघटक पूर्वपद प्रयोज्य शाब्दबोधीय विषयता, शाब्दबोधः पूर्वोक्तरीत्या तथा उपपादनीयः। यादि अजादि कप्रत्ययावधि स्वादि अजादि स्वादि प्रत्ययनिष्ठ स्वाव्यवहित पूर्वत्व संबंधावच्छिन्न प्रकारता निरूपित पूर्वत्वावच्छिन्न विषयता। एवं खलु? तर्हि अस्याः विषयतायाः व्यापक विषयता सुप्तिङन्तं पदं स्वादिस्व सर्वनाम स्थानेषु इति सूत्रद्वय घटक शाब्दबोधीय विषयता अन्यतरत्वेन रूपेण व्यापक विषयता भवति। यतोहि यत्र यत्र यचिभम् इत्यस्य प्राप्तिः वर्तते तत्र तत्र स्वादिस्व सर्वनाम स्थानेषु सुप्तिङन्तं पदम् इत्यनयोः सूत्रयोर्मध्ये कस्यचित् एकस्य सूत्रस्य प्राप्तिः भवति न वा? भवति। तर्हि अन्यतरत्वेन रूपेण सूत्रद्वय घटक पद प्रयोज्य विषयता यचिभम् इति सूत्र घटक पूर्व पद प्रयोज्य विषयतायाः व्यापक विषयता भवति। एवं खलु? तर्हि अन्यतरत्वं व्यापकतावच्छेदकं लब्धम्। इदानीं तद् व्यक्तित्वमपि व्यापकतावच्छेदकं भवति। यतोहि यचिभम् इति सूत्र घटक पूर्व पद प्रयोज्य शाब्दबोधीय विषयता यत्र यत्र वर्तते तत्र तत्र स्वादिस्व सर्वनाम स्थाने सूत्र घटक पूर्व पद प्रयोज्य शाब्दबोधीय विषयता अस्ति न वा? अर्थात यत्र यत्र केवलं सुबंत स्थले चिन्तयन्तु। सुबंत स्थले यचिभम् इत्यस्य कुत्र कुत्र प्रवृत्तिर्भवति? अजादौ प्रत्यये परत एव प्रवृत्तिर्भवति। किन्तु स्वादिस्व सर्वनाम स्थानेषु इत्यस्य अजादौ प्रत्यये हलादौ प्रत्यये च प्रवृत्तिः भवति। तर्हि यत्र यत्र यचिभम् इत्यस्य प्रवृत्तिः अपेक्षिता अस्ति इत्युक्ते यचिभम् इति शास्त्रीय उद्देश्यतावच्छेदकं वर्तते, तत्र सर्वत्रापि स्वादिषु सर्वनाम स्थानेषु इति शास्त्रीय उद्देश्यतावच्छेदकम् अस्ति न वा? अस्ति। तर्हि यचिभम् इति शास्त्र घटक पूर्व पद प्रयोज्य शाब्दबोधीय विषयतायाः स्वादिस्व सर्वनाम स्थानेषु इति सूत्र घटक पूर्व पद प्रयोज्य शाब्दबोधीय विषयता तद्व्यक्तित्वेन रूपेण व्यापक विषयता भवति। तर्हि अत्र व्यापकतावच्छेदकं किं लब्धम्? तद्व्यक्तित्वं स्वादिस्व सर्वनाम स्थानेषु इति सूत्र घटक पूर्व पद प्रयोज्य शाब्दबोधीय विषयता वृत्ति तद्व्यक्तित्वमपि व्यापकतावच्छेदकं लब्धम्। एवं खलु? अत्र समन्वयः तदा न स्यात्। कुतः? स्वव्यापकत्वं तु उभयत्रापि वर्तते। विषय स्वघटक पद प्रयोज्य विषयता स्वपदेन
यचिभम स्वघटक पद प्रयोज्य शाब्द बोधीय विषयतानिष्ठ व्यापकता निरूपित व्याप्यता निरूपित व्यापकतावच्छेदकत्वम उभयत्रापि वर्तते। अन्यतरत्वेपि अस्ति तद्व्यक्तित्वेपि अस्ति इति अन्यतरत्वेपि सः धर्मः गच्छति तद्व्यक्तित्वेपि गच्छति न वा? किन्तु यदा द्वितीयः सम्बन्धः परिष्कृतः खलु स्वव्यापकतावच्छेदक विशिष्ट भिन्नत्वं, द्वितीय संबंधस्य स्थाने अयं संबन्धः निवेशितः, तत्र स्वव्यापकत्व स्वभिन्नत्व इति अस्ति। तर्हि यदि द्वितीय संबंध प्रथम संबंधे व्यापकतावच्छेदक पदेन कः धर्मः गृहीतः? तद्व्यक्तित्वं यदि गृहीतं तर्हि द्वितीय संबंधेपि व्यापकतावच्छेदक पदेन कः धर्मः ग्राह्यः? तद्व्यक्तित्वं। तद्व्यापकत्वं कुत्र अस्ति? अन्यतरत्वे। स्वभिन्नत्वमपि तद्व्यक्तित्व भिन्नत्वमपि अन्यतरत्वे अस्ति न वा? तर्हि व्यापकतावच्छेदक विशिष्टः धर्मः कः जातः? तद्भिन्नत्वम् अन्यतरत्वे नास्ति, तद्व्यक्तित्वे एव अस्ति। अतः तद्व्यक्तित्वावच्छिन्न व्यापकतावत् विषयताक शास्त्रस्य केवलं स्वादिस्व सर्वनाम स्थानेषु इत्यस्त्यैव बाधः स्यात्। सुप्तिङन्तं पदम् इत्यस्य बाधा न स्यात्। एवं खलु अत्र भवतां प्रश्नः स्यात्, यथा तद्व्यक्तित्वेन रूपेण व्यापकतामादाय यचिभम् इति शास्त्रं स्वादिस्व सर्वनाम स्थानेषु इत्यस्य बाधकं भवति, तद्वत् सुप्तिङन्तं पदम् इत्यस्य कुतो न बाधकं भवति? यतो सुप्तिङन्तं पदम् इति विषयता तद्व्यक्तित्वेन रूपेणापि यचिभम् इति शास्त्रीय शाब्दबोधीय विषयतायाः व्यापिका न भवति। यतोहि कदा व्यापकत्वं नाम व्यापक विषयता कदा स्यात्? यदा तद्वन्निष्ठात्यन्ताभावा प्रतियोगित्वं स्यात् तदा। तद्वन्निष्ठात्यन्ताभावा प्रतियोगित्वं स्यात् तदा एव व्यापकत्वं खलु। इदानीं यचिभम् इति शास्त्रस्य प्राप्तिः राज्ञः इत्यत्र अस्ति न वा? राजन् नस्। तर्हि राजन् इत्यत्र यचिभम् इति शास्त्र घटक पूर्व पद प्रयोज्य शाब्दबोधीय विषयतायाः अधिकरणं वर्तते राजन्। तत्र सुप्तिङन्तं पदम् इति शास्त्रीय शाब्दबोधीय विषयतायाः अभावः अस्ति न वा? तर्हि राजन् इत्यत्र सुप्तिङन्तं पदम् इत्येतत् शास्त्र घटक पद प्रयोज्य शाब्दबोधीय विषयता नास्ति। अयम् अभावः लब्धो न वा? तर्हि अत्यन्ताभावस्य प्रतियोगित्वमेव सुप्तिङन्तं पदम् इति शास्त्रीय शाब्दबोधीय विषयतायां भवति, अप्रतियोगित्वं न भवति इति कृत्वा यचिभम् इत्येतत् सूत्रजन्य शाब्दबोधीय विषयतायाः तद्व्यक्तित्वेन रूपेण व्यापक विषयता सुप्तिङन्तं पदम् इति शास्त्रस्य शाब्दबोधीया विषयता न भवति। तस्मात् इदं न वक्तुं शक्यते यत् यचिभम् इति सूत्रं तद्व्यक्तित्वेन रूपेण सुप्तिङन्तं पदम् इत्यस्यैव बाधकं स्यात् इति वक्तुं न शक्यते। स्वादिषु सर्वनाम स्थानेषु इत्यस्यैव बाधकं स्यात्, सुप्तिङन्तं पदम् इत्यस्य बाधकं न स्यात्। तथा सति राजन्यः, राजन् शब्दात् यत् प्रत्यय कृते राजन्यः इति रूपं सिद्ध्यति। यत् प्रत्ययः सुबन्तात् भवति खलु, तर्हि राजन् शब्दस्य प्रत्ययलोपे प्रत्यय लक्षणम् इति सूत्रेण लुप्यमान प्रत्ययमादाय सुप्तिङन्तं पदम् इति सूत्रेण पद संज्ञा स्यात्। पद संज्ञायां न लोपः प्रातिपदिकान्तस्य, प्रातिपदिक संज्ञकं यत् पदं राजनिति तदन्तस्य नस्य लोपः स्यात् इत्यर्थकेन न लोपः प्रातिपदिकान्तस्य इति सूत्रेण नकार लोपापत्तिः स्यात्। एवं खलु एतद् दोषवारणाय द्वितीय संबंधस्य स्थाने इदानीं किञ्चित् परिवर्तनं क्रियते। द्वितीय संबन्धः टीकाया स्वव्यापकतावच्छेदका व्यापकत्वम् इति द्वितीयः संबन्धः आसीत्, तस्य परिष्कारः अस्माभिः यः कृतः स्वव्यापकतावच्छेदक विशिष्ट भिन्नत्वं, तत्र द्वौ सम्बन्धौ तु पूर्वतः एव निवेशितौ स्तः। इदानीं मध्ये एकः सम्बन्धः निवेश्यते, स्वव्यापकत्व इति सम्बन्धः पूर्वतः एव आसीत्, अन्ते स्वभिन्नत्व
मध्ये एकः सम्बन्धः निवेश्यते। स्वाश्रय विषयता, अव्याप्य विषयता, अवृत्तित्व। कः सम्बन्धः? अवृत्तित्व इति सम्बन्धः अपेक्षते। एवं खलु? तर्हि स्वव्यापकत्व, स्वाश्रय विषयता, व्याप्य विषयता, वृत्तित्व, स्वभिन्नत्व त्रिभिः सम्बन्धैः व्यापकतावच्छेदक विशिष्ट भिन्नत्वम्। त्रिभिः सम्बन्धैः व्यापकतावच्छेदक विशिष्टः यः तद् भिन्नत्वम् अपेक्षते, तदा एव विषयता विशिष्टः, अपवाद पदार्थ घटक विषयता विशिष्टः धर्मः सः भविष्यति। एवं खलु? इदानीं दोषवारणात् पूर्वम् एकत्र अस्य समन्वयः अपेक्षते न वा? दोषवारणात् पूर्वं समन्वयः, इदानीं पूर्वं दोषं वारयामि, तदनन्तरं समन्वयं दर्शयिष्यामि। किं किम्? स्वाश्रय विषयता, अव्याप्य विषयता, अवृत्तित्वम्। स्वं तद्व्यक्तित्वं, स्वाश्रय विषयता इत्युक्ते तद्व्यक्तित्वावच्छिन्न विषयता, तद्व्यक्तित्वावच्छिन्न विषयताया अव्याप्या या विषयता। व्याप्यत्वं नाम तदभावाधिकरण निरूपित अवृत्तित्वम्। व्याप्यत्वं नाम, व्याप्यत्वं नाम, अव्याप्यत्वं नाम तदभावाधिकरण निरूपित वृत्तित्वम्। एवं खलु? व्याप्यत्वं नाम, अव्याप्यत्वं नाम, अव्याप्यत्व भी बोलो भाई। हाँ, पुनः उच्यताम्। हाँ, फिर अवृत्तित्वम् अलग अलग करके बोलो भैया। तदभावाधिकरण निरूपित अवृत्तित्वम् व्याप्यत्वम्, तदभावाधिकरण निरूपित वृत्तित्वम् अव्याप्यत्वम्। एवम् अस्ति खलु? तर्हि इदानीं तदव्यक्तित्वावच्छिन्न विषयतायाः अव्याप्य विषयता सा एव विषयता स्यात् या विषयता तदव्यक्तित्वावच्छिन्न विषयतायाः अभावाधिकरणे वृत्ति स्यात् रहे। तदव्यक्तित्वावच्छिन्न विषयता भावाधिकरण में जो विषयता रह जाए उस विषयता को तदव्यक्तित्वावच्छिन्न विषयता अव्याप्य विषयता कहेंगे। न अवगतम्? व्यापकत्वं न अपेक्षते। यत्र व्यापकत्वं न अपेक्षितं भवति तत्र इदानीं व्याप्य विषयता न स्यात्। व्यापकः स्यात् न वा स्यात् इति न आग्रहः, व्याप्य विषयता न स्यात्। एवं खलु? कुतः इति चेत् व्यापकतावच्छेदक विशिष्टाधर्म अन्यतरत्वं न अपेक्षते। व्यापकतावच्छेदक वैशिष्ट्यम् अन्यतरत्वे न गच्छेत्, तदर्थम् अयं यत्नः। तर्हि अत्र व्यापकत्व निवेशस्य आवश्यकता न वर्तते, केवलं सा विषयता व्याप्य विषयता न स्यात्। एवं खलु? तर्हि स्वाश्रय विषयता अव्याप्य विषयता अवृत्तित्व, अयम् अस्य सम्बन्धस्य अर्थः अवगतः। स्वपदेन तद्व्यक्तित्वं, स्वपदेन वस्तुतः व्यापकतावच्छेदक धर्मः ग्राह्यः। तर्हि व्यापकतावच्छेदक धर्मावच्छिन्न विषयता अभावाधिकरण निरूपित वृत्तिः यस्यां विषयतायां भवति सा विषयता स्वाश्रय विषयता अव्याप्य विषयता भविष्यति। एवं खलु? तत्र अवृत्तित्वम् अपेक्षते। तर्हि अत्र पश्यन्तु, यचिभं स्वादिस्व सर्वनाम स्थानेषु
सुप्तिङन्तम पदम यचिभम इत्यनेन स्वादिस्व सर्वनाम स्थानेषु सुप्तिङन्तम पदम इत्यनयोः शास्त्रयोः बाधः कर्तव्यः वर्तते अस्ति खलु। दोषः कथम आयाति स्म यतोहि दोषः कथम आयाति स्म सैकति दोषः कथम आयाति स्म व्यापकतावच्छेदक विशिष्टः धर्मः अन्यतरत्वं भवति स्म तद्भिन्नत्वं तद्व्यक्तित्वे एव भवति स्म अन्यतरत्वे न भवति स्म इति कृत्वा दोषः आयाति स्म। दोषः वारणीयश्चेत् अस्माकं लक्ष्यं कुत्र स्यात् व्यापकतावच्छेदक विशिष्टः धर्मः अन्यतरः भवेत्। कोऽपि धर्मः भवेत् कः धर्मः भविष्यति इति वयं ज्ञास्यामः किंतु व्यापकतावत् नहीं समझे। दोष कैसे हो रहा था भैया, टारगेट पे ध्यान रखो। दोष कैसे हो रहा था, विशिष्टः धर्मः अन्यतरत्व धर्मः भवति स्म एवं खलु। अत्र पश्यन्तु स्वव्यापकतावच्छेदक विशिष्ट भिन्नत्वम् इति द्वितीय संबंधे व्यापकतावच्छेदक विशिष्टः कः भवति स्म अन्यतरत्वं। स्वव्यापकत्व स्वभिन्नत्व इत्युभय संबंधेन व्यापकतावच्छेदक विशिष्टः धर्मः अन्यतरत्वं भवति स्म तद्भिन्नत्वं तद्व्यक्तित्वे एव भवति स्म अन्यतरत्वे न भवति स्म इति कृत्वा तद्व्यक्तित्वावच्छिन्न व्यापकतावद् विषयताक शास्त्रस्य स्वादिषु सर्वनाम स्थानेषु इत्यस्यैव बाधः भवति स्म। अतः उभयोः शास्त्रयोः बाधः न भवति स्म इति कृत्वा दोषः। यदि दोषः वारणीयश्च तस्माभिः किं करणीयम्, जिसके कारण दोष आया था उसको खत्म करना। किसके कारण दोष आया था, व्यापकतावच्छेदक विशिष्ट। व्यापकतावच्छेदक विशिष्ट अन्यतरत्वम होवो तारपरे दोष होवे। व्यापकतावच्छेदक विशिष्टम अन्यतरत्वम होवे तारपरे दोष होवे। दोषा न स्यात् तदर्थम व्यापकतावच्छेदक वैशिष्ट्यम अन्यतरत्वे न स्यात् तदर्थम यत्नः कर्तव्यः। तर्हि अनेन परिष्कारेण अस्माभिः किं कर्तव्यमस्ति, पहले टारगेट निर्धारित करो। इस परिष्कार से हमको करना क्या है कि अन्यतरत्व में व्यापकतावच्छेदक वैशिष्ट्य न जाए, ये हमको ध्यान में रखना है। अब इदानीं त्रिभिः संबंधैः व्यापकतावच्छेदक वैशिष्ट्यं निवेशितम्। तर्हि द्वितीय संबंधे स्वव्यापकत्वं तु अस्ति। व्यापकतावच्छेदक पदेन कः धर्मः, दोषदान काले व्यापकतावच्छेदक पदेन कः धर्मः लब्धः आसीत्, तद्व्यक्तित्वं। तद्व्यापकत्वम् अन्यतरत्वे अस्ति न वा इति प्रथम संबंधः पूर्ववत् वर्तते। स्वभिन्नत्वम् अपि अस्ति न वा, अस्ति। द्वितीयः सम्बन्धः अपि अस्ति, तृतीयः सम्बन्धः अपि वर्तते। द्वितीयः सम्बन्धः नास्ति। कुतः न वर्तते, यतोहि तद्व्यक्तित्वावच्छिन्न विषयता इत्युक्ते स्वादिस्व सर्वनाम स्थानेषु इत्येतत् शास्त्रीय तद्व्यक्तित्वावच्छिन्न विषयता। द्वितीय संबंध घटक स्वाश्रय पदेन स्वाश्रय विषयता पदेन किं शास्त्रीया शाब्दबोधिया विषयता गृह्यते, स्वादिस्व तद्व्यक्तित्वावच्छिन्न विषयता। कस्य शास्त्रस्य शाब्दबोधिया विषयता भवति स्म, तत्तदेव विलम्बः कथं भवति। तर्हि द्वितीय संबंधे स्वाश्रय विषयता, स्वपदेन तद्व्यक्तित्वम्, आश्रय पदस्य अर्थः अवच्छिन्नत्वम्। तर्हि तद्व्यक्तित्वावच्छिन्न विषयता का विषयता वर्तते इति सूत्रीया शाब्दबोधिया विषयता। तस्याः विषयतायाः अभावाधिकरणं भवति रामः इति सुबन्तम् भवति न वा। अत्र स्वादिस्व सर्वनाम स्थानेषु इत्येतत् शास्त्रीया शाब्दबोधिया विषयता वर्तते, नास्ति। तर्हि स्वादिस्व सर्वनाम स्थानेषु इत्येतत् सूत्रीय शाब्दबोधीय विषयतायाः अभावाधिकरणं भवति रामः इति सुबन्तम्।
तत्र सुप्तिङन्तं पदम इति शास्त्रीया शाब्दबोधिया विषयता अस्ति न वा? अस्ति। अतः इदानीम् अव्याप्य विषयता पदेन स्वभावाधिकरण निरूपित वृत्ति विषयता सुप्तिङन्तं पदम इति शास्त्रीय शाब्दबोध विषयता ग्रहीतुं शक्यते। तर्हि तद व्यक्ति स्वाश्रय विषयता अव्याप्य विषयता का विषयता जाता? तादृश विषयता वृत्तित्वमेव अन्यतरत्वे अस्ति, अवृत्तित्वं नास्ति। इदानीम् अन्यतरत्वेन बाध्य बाधक भावः क्रियते स्म। तर्हि अन्यतर माने होता है भैया दो शास्त्र को लो, इन दोनों शास्त्र का शाब्द बोध करो, तो दो शाब्द बोधीय विषयता होगी कि नहीं? उस दो शाब्द बोधीय विषयता में अन्यतरत्व रहेगा। यहां पर दो शास्त्र किसको लिए थे? तो स्वादिस्व सर्वनाम स्थानेषु सुप्तिङन्तं पदम इति शास्त्र द्वय घटक पद प्रयोज्य शाब्द बोधीय विषयता में अन्यतरत्व है कि नहीं? तो जो दो शाब्द बोधीय विषयता लिए तो अन्यतरत्व इसमें भी रहेगा, इसमें भी रहेगा, रहेगा ना? तर्हि अत्र अव्याप्य विषयता का विषयता भवति? स्वाश्रय विषयता अव्याप्य विषयता का विषयता भवति? न न वद का विषयता भवति? शाब्दबोधीय विषयता अव्याप्य विषयता भवति। तस्यां विषयतायाम् अन्यतरत्वं वृत्ति वर्तते अवृत्ति वास्ति? वृत्ति वर्तते, अस्माकं तु अवृत्तित्वम् अपेक्षते। द्वितीय संबंधे स्वाश्रय विषयता अव्याप्य विषयता अवृत्तित्वम् अपेक्षते एवं खलु, किन्तु वृत्तित्वमेव अस्ति। अतः एकसत्त्वेपि द्वयं नास्ति इति रीत्या द्वयसत्त्वेपि एकं नास्ति इति प्रतीत्या त्रिभिः संबन्धैः तद व्यक्तित्व वैशिष्ट्यम् अन्यतरत्वे नागतम्। तीन संबंध में से कोई यदि एक भी संबंध नहीं गया तो तीनों संबंध से वैशिष्ट्य नहीं गया एवं खलु। तर्हि त्रिभिः संबन्धैः वैशिष्ट्यं कुत्र गच्छति? एवं चिन्तयन्तु एक्स इत्यत्र गच्छति, अन्यतरत्वे न गच्छति। वो एक्स कौन है वो बताएंगे। त्रिभिः संबन्धैः व्यापकतावच्छेदक विशिष्टः कह जाता है एक्स, तद भिन्नत्व अन्यतरत्व न जातः, तद भिन्नत्वम् अन्यतरत्वे अस्ति न वा? अस्ति। अतः अन्यतरत्वावच्छिन्न व्यापकता व्यापकताक शास्त्रस्य शास्त्रयोः यचिभम् इत्यनेन बाधः भवति। तर्हि अत्र व्यापकतावच्छेदक विशिष्ट भिन्नत्वम् अन्यतरत्वे आगतं न वा? व्यापकतावच्छेदक विशिष्टः एक्स, तद अहं ज्ञापयिष्यामि किं भवति। तर्हि व्यापकतावच्छेदक विशिष्ट भिन्नत्वम् अन्यतरत्वे अस्ति न वा? अतः अन्यतरत्वावच्छिन्न व्यापकतावद् विषयताक शास्त्रयोः स्वादिस्व सर्वनाम स्थानेषु सुप्तिङन्तं पदम् इत्यनयोः शास्त्रयोः यचिभम् इत्यनेन बाधा स्यत्स्यति। तथा च राजन्यः इत्यत्र नकार लोपापत्ति रूपः दोषः न वर्तते। एवं अवगतम्? इदानीम् एकवारं पठन्तु, पंक्तिं पठन्तु। न चैवमपि यचिभमिति शास्त्रेण बाध्यसामान्यचिन्तया सुप्तिङन्तं स्वादिषु इति शास्त्रद्वय बाधानापत्तिः तदुभय शास्त्रीय विषयताद्वय वृत्त्यन्यतरत्वस्य स्वव्यापकतावच्छेदक स्वादिषु इति शास्त्रीय विषयता वृत्ति तद्व्यक्तित्वव्यापकत्वात्। तथा च राजन्य इत्यत्र सुप्तिङन्तमिति पदत्वेन नलोपापत्तिरिति वाच्यम्। स्वव्यापकतावच्छेदका व्यापकत्वेति द्वितीय संबंध स्थाने स्वव्यापकत्व स्वाश्रय विषयता अव्याप्य विषयता अवृत्तित्वोभय संबंधेन स्वव्यापकतावच्छेदक विशिष्ट भिन्नत्वम् इत्यस्य निवेशेन उक्तान्यतरत्वस्य
स्वव्यापकतावच्छेदक स्वादिषु इति शास्त्रीय विषयता वृत्ति तद व्यक्तित्व व्यापकत्वेपि तत्तद्व्यक्तित्वाश्रय विषयता भाववती रामः इति सुबन्ते सुप्तिङन्तमिति शास्त्रीय विषयतायाः सत्त्वेन तस्याः व्याप्यत्वाभावात् स्वाश्रय विषयता व्याप्यत्वाभावात् इत्युक्ते तस्याः विषयतायाः अव्याप्यत्वात् एवं खलु तस्याः विषयतायाः अव्याप्यत्वात् एवं खलु हाँ या अव्याप्या भवति तत्र व्याप्यत्वाभावः तिष्ठति एव खलु हाँ स्वाश्रय विषयता अव्याप्य विषयता अवृत्तित्व रूप द्वितीय संबंधा भावेन एकसत्वेपि द्वयं नास्ति इति न्यायेन उभय संबंधेन स्वविशिष्ट भिन्नत्वस्य उभय संबंधेन स्वविशिष्टः कः एक तद भिन्नत्वस्य अत्र उभय संबंधेन स्वविशिष्टः कः भवति इति ग्रन्थेन लिखितम् अहं बोधयिष्यामि किन्तु उभय संबंधेन स्वविशिष्टः कश्चन भवति तद भिन्नत्वस्य अन्यतरत्वे सत्त्वेन बाधः भविष्यति तद भिन्नत्वस्य उभय संबंधेन स्वविशिष्ट भिन्नत्वस्य सत्त्वेन उभय कुत्र सत्त्वेन न कुत्र सत्त्वेन अन्यतरत्वे सत्त्वेन अन्यतरत्वावच्छिन्न व्यापकतावत् विषयताक शास्त्रयोः स्वादिषु सर्वनाम स्थानेषु सुप्तिङन्तं पदम् इत्यनयोः यचीभम् इत्यनेन बाधः सिद्ध्यति एवं खलु बाधः सिद्ध्यति अत्र भवतां जिज्ञासा वर्तते स्वविशिष्टः कः भवति व्यापकतावच्छेदक विशिष्टः कः भवति इति एका जिज्ञासा द्वितीया समन्वयः कथं भवति इदानीम् अन्तिमः परिष्कारः कः जातः अपवाद पदार्थस्य अयम् अन्तिमः परिष्कारः अन्तिमः परिष्कारः कः जातः स्वघटक पद प्रयोज्य विषयता विशिष्ट धर्मावच्छिन्न व्यापकतावद् विषयताक शास्त्रस्य स्वेन बाधः विषयता वैशिष्ट्यञ्च धर्मे स्वव्यापकत्व स्वव्यापकतावच्छेदकत्व एवञ्च स्वव्यापकतावच्छेदक विशिष्ट भिन्नत्व इत्युभय संबंधेन द्वितीय संबंध घटक वैशिष्ट्यञ्च स्वव्यापकत्व स्वाश्रय विषयता व्याप्य विषयतावृत्तित्व स्वभिन्नत्व इति त्रिभिः संबंधैः एवं खलु तदा समन्वयः एकत्र यत्र यत्र यस्मिन् यस्मिन् स्थले व्याप्य व्यापक भावः चिकीर्षितः वर्तते तस्मिन् तस्मिन् स्थले समन्वयः कर्तव्यः खलु तर्हि कुत्र समन्वयः कर्तव्यः तदा स्पष्टता भवति यदि नोच्यते चेत् अत्र तु वारणं जातम् इदं लक्षणं कुत्र समन्वयति इति एकवारं ज्ञापयन्तु चेत् तदा कदाचित् क्लेशः स्यात् खलु तर्हि कुत्र समन्वयः अस्तु आद्गुणः वृद्धिरेचि अत्र समन्वयः क्रियते समन्वयात् पूर्वं यत्र तद व्यक्तित्वमपि अत्र किं किं जातम् अत्र किं किं जातमस्ति तस्य समरी पूर्वं गृह्यता तदा तत्र समन्वये क्लेशः न भविष्यति यहाँ क्या क्या हुआ कि जब द्वितीय संबंध निवेश कर दिए तो व्यापकतावच्छेदक तद व्यक्तित्व भी हो रहा था अन्य तरत्व भी हो रहा था दोनों स्थिति थी व्यापकतावच्छेदकः धर्मः तद व्यक्तित्वमपि भवति स्म अन्यतरत्वमपि भवति स्म किन्तु स्वव्यापकतावच्छेदक विशिष्टः धर्मः अन्यतरत्वं न भवति स्म एवं खलु अन्यतरत्वं न भवति स्म इति कृत्वा अत्र दोषः पारितः तर्हि यत्र स्व व्यापकतावच्छेदकं तद व्यक्तित्वं भवति अथ च अन्यतरत्वमपि व्यापकतावच्छेदकं भवति तत्र व्यापकतावच्छेदकं यद् अन्यतरत्वं भवति तद् स्वव्यापकतावच्छेदक विशिष्टा धर्मा भवितुं न अर्हेत्
जहां पर तद व्यक्तित्व भी, यहां पर क्या क्या हुआ था प्रलय जी, ज्यादा गंभीर हो गए हो इसलिए, हाँ वदतु। अत्र किम किम अभवत्, व्यापकतावच्छेदकम तद व्यक्तित्वम अथ च व्यापकतावच्छेदकम अन्यतरत्वम इति द्वयं लब्धम, किंतु वारणं कथं जातं, यतोहि द्वितीय संबंधेन व्यापकतावच्छेदक विशिष्टः अन्यतरत्वं न भवति, कश्चन अन्यः भवति, अन्यतरत्वं न भवति। तर्हि यत्र समन्वयः अन्यत्र अन्यत्र इष्टस्थलेपि व्यापकतावच्छेदकं यत्र तद् व्यक्तित्वमस्ति अन्यतरत्वमस्ति, तत्रापि स्वविशिष्ट, पूर्वं कथं भवति स्म, स्वविशिष्टाधर्मः अन्यतरत्वं भवति स्म, तद् भिन्नत्वं तद् व्यक्तित्वे एव भवति स्म। अतः एकस्य शास्त्रस्य एकेन शास्त्रेण बाधः भवति स्म। किन्तु इदानीं व्यापकतावच्छेदक विशिष्टः अन्यतरत्वं न भविष्यति, भविष्यति न भविष्यति, कश्चन अन्यः भविष्यति, तद् भिन्नत्वं कुत्र आगमिष्यति, अन्यतरत्वे आगमिष्यति। अतः अत्र यथा अन्यतरत्वावच्छिन्न व्यापकता वत् विषयताक शास्त्रयोः बाधः, तद्वत् तत्रापि अन्यतरत्वावच्छिन्न विषयताक अन्यतरत्वावच्छिन्न व्यापकतावद् विषयताक शास्त्रयोः बाधः स्यात्। अतः तत्र अस्माभिः किं करणीयमस्ति, व्यापकतावच्छेदकम् अन्यतरत्वम्, अन्यतरत्वं व्यापकतावच्छेदक अन्यतरत्वे व्यापकतावच्छेदक वैशिष्ट्यं वक्तव्यम्, पुनः तद् भिन्नत्वं तद् व्यक्तित्वे वक्तव्यमस्ति इति एकं। द्वितीयं, यदि व्यापकतावच्छेदक वैशिष्ट्यम् अन्यतरत्वे नागच्छति, तदा दोषः कः स्यात्, उभयोः शास्त्रयोः बाधापत्ति। यदि लक्ष्यासिद्धिरूपः दोषः न भवति चेत् फलाभावात् उभयोः शास्त्रयोः बाधः अपवादत्वात् किमर्थं करणीयः, न अवगतम्। पूर्वम् एकवारं समन्वयं प्रदर्शयामि, तदनन्तरं वक्ष्यामि। आद्गुणः वृद्धिरेचि, तर्हि वृद्धिरेचि इति सूत्र घटक आत् इति पद प्रयोज्य शाब्दबोधीय विषयता वैशिष्ट्यं तद व्यक्तित्वे वक्तव्यं वर्तते, अन्यतरत्वे न वक्तव्यमस्ति। तदर्थं व्यापकतावच्छेदक विशिष्टः धर्मः अन्यतरत्वम् इति वक्तव्यं, तदा एव तत् सम्भवति। तर्हि अत्र वृद्धिरेचि इति सूत्र घटक आत् इति पद प्रयोज्य शाब्दबोधीय विषयतायाः व्यापिका विषयता आद्गुणः इति शास्त्र घटक आत् इति पद प्रयोज्य शाब्दबोधीया विषयतापि भवति तद्व्यक्तित्वेन रूपेण। अथ च आद्गुणः इकोयणचि इति शास्त्रद्वय घटक पद प्रयोज्य शाब्दबोधीय विषयता द्वय वृत्ति अन्यतरत्वमपि व्यापकतावच्छेदकं भवति। एवंच अन्यतरत्वेन आद्गुणः इति शास्त्र घटक आत् इति पद प्रयोज्य विषयता अथ च इको यणचि इति सूत्र घटक इक् पद प्रयोज्य विषयता अथवा इको यणचि इति अत्र यदि क्लेशः भवति तर्हि अतो गुणे इति गृह्यता। अतो गुणे अवर्णान्तात् अपदान्तात् अकारात् गुणे परतः पूर्वपरयोः स्थाने पररूपमेकादेशस्य। तर्हि अत्र आद्गुणः अतो गुणे इत्येतत् उभय शास्त्र घटक आत् इति पद प्रयोज्य शाब्दबोधीय विषयता अतो गुणे इति सूत्र घटक
अतः इति पद प्रयोज्य शाब्दबोधीय विषयता वृत्ति तद व्यक्तित्व अन्यतरत्वं व्यापकतावच्छेदकं भवति न वा? अन्यतर विषयता व्यापिका भवति न वा? अतः व्यापकतावच्छेदकम् अन्यतरत्वं तर्हि तद व्यक्तित्वमपि अन्यतरत्वमपि एवं खलु? तर्हि ये दोनों हैं एवं खलु, और ये दोनों हैं। उभय वृत्ति अन्यतरत्वं कुत्र स्थास्यति? आपका नाम क्या है? राजकुमार उत्तम जी। राजकुमारोत्तम वृत्ति अन्यतरत्वं कुत्र स्थास्यति? राजकुमारे उत्तमे च एवं खलु? इन दोनों में रहेगा ना? सर सोच कर, अन्य तद्वृत्ति अन्यतरत्वम् अत्र स्थास्यति न स्थास्यति। सैकत तव नाम किमस्ति? सैकत सौम्यजित उभय वृत्ति अन्यतरत्वं तत्र स्थास्यति। तर्हि किम् आगतं? तदन्यतरत्वं भिन्नम् एतद् उभय वृत्ति अन्यतरत्वं भिन्नम्। भिन्नं भिन्नम् अस्ति न वा? भिन्नं भिन्नम् अस्ति। तर्हि यथा वृद्धिरेचि इति शास्त्र घटक पद प्रयोज्य विषयता यह अन्यतरत्वेन रूपेण व्यापक विषयता आद्गुणः अतो गुणे इति शास्त्रद्वय घटक पद प्रयोज्य विषयता भवति। तदवत् आद्गुणः इको यणचि इति शास्त्रद्वय घटक पद प्रयोज्य विषयतापि अन्यतरत्वेन रूपेण व्यापिका स्यात् एवं खलु? अस्ति। तर्हि एवं अत्र एवं अवगच्छन्तु। आद्गुणः अतो गुणे अत्र आद्गुणः इको यणचि इति मनसि स्थापनीय। व्यापकतावच्छेदकम् अन्य एतदुभयवृत्ति अन्यतरत्वमपि अस्ति, एतदुभयवृत्ति अन्यतरत्वमपि अस्ति। अस्ति खलु? इदानीं स्वाश्रय स्वपदेन वृद्धिरेचि इति सूत्र घटक आत्पद प्रयोज्य शाब्दबोधीय विषयता वृत्ति तद व्यक्तित्वं स्वाश्रय विषयता आत् इति पद प्रयोज्य शाब्दबोधीय विषयता तस्याः विषयतायाः अव्याप्य विषयता ग्राह्य। तस्याः विषयतायाः अव्याप्य विषयता। तर्हि अव्याप्य विषयता पदेन एजव्यवहित ये च निष्ठ पूर्वत्व स्वाव्यवहित पूर्वत्व संबंधावच्छिन्न प्रकारता निरूपित विशेष्यताख्य विषयता गृह्यते तस्याः विषयतायाः अभावः शुद्ध्युपास्यः इत्यत्र अजव्यवहित पूर्वत्व विशिष्ट इक्त्वावच्छिन्न इगनिष्ठ इक् पद प्रयोज्य शाब्दबोधीय विषय शाब्दबोधीय विषयता सुधि उपास्य इत्यत्र इकारे सुधि शब्दावयव इकारे अस्ति न वा? अस्ति। किंतु आत् इति पद प्रयोज्य शाब्दबोधीय विषयता अस्ति तत्र नास्ति। यदि न वर्तते तर्हि किम आगतम्? यत् स्वाश्रय विषयतायाः अभावाधिकरणे अभावाधिकरणं किं लब्धम्? सुधि उपास्य इति लब्धम्। स्वाश्रय विषयतायाः अभावाधिकरणं किं लब्धम्? सुधि उपास्य इति। तादृश विषयता वृत्ति अन्यतरत्वं कीदृशम् अन्यतरत्वं वर्तते? आद्गुणः इको यणचि इति सूत्रद्वय घटक पद प्रयोज्य शाब्दबोधीय विषयता वृत्ति अन्यतरत्वमेव वर्तते एवं खलु? अवृत्ति अन्यतरत्वं किमस्ति? आद्गुणः
अतो गुणे इत्येतत् सूत्र घटक शाब्द बोधीय विषयता वृत्ति अन्यतरत्वम्। अत्र वृत्ति अस्ति, अवृत्ति वा वर्तते? अवृत्ति वर्तते। अतः स्वाश्रय विषयता अव्याप्य विषयता अवृत्तित्व संबंधेन, यदि व्यापक विषयता पदेन आद गुणः इको यणचि इति सूत्रद्वय घटक पद प्रयोज्य शाब्दबोधीय विषयता वृत्ति अन्यतरत्वं गृह्यते, तदा अवृत्तित्वम् आद गुणः अतो गुणे इति सूत्रद्वय घटक शाब्दबोधीय विषयता वृत्ति अन्यतरत्वस्य अत्र अवृत्तित्वं वक्तव्यम्। यदि अत्र गृह्यते चेत् तत्र गृह्यते चेत् अस्य एतत् विषयता द्वय वृत्ति अन्यतरत्वस्य अवृत्तित्वं वक्तव्यम्। एवं खलु? तर्हि अत्र अवृत्ति भवति आद् गुणः अतो गुणे इति सूत्रद्वय घटक पद प्रयोज्य शाब्दबोधीय विषयता वृत्ति अन्यतरत्वं स्वाश्रय विषयता अव्याप्य विषयता अवृत्ति भवति। भवति न वा? यतोहि आद् गुणः इत्यस्यापि प्राप्ति न वर्तते, अत्र अतो गुणे इत्यस्यापि प्राप्ति नास्ति। एवं खलु? तर्हि अवृत्ति जाता, अन्यतरत्वे अवृत्तित्वम् आगतम्। तर्हि स्वव्यापकत्व, स्वभिन्नत्व, स्वाश्रय विषयता अव्याप्य विषयता अवृत्तित्व इत्युभय संबंधेन इति त्रिभिः संबंधैः व्यापकतावच्छेदक विशिष्टः धर्मः अन्यतरत्व रूपो धर्मः तद्भिन्नत्वम् तद्व्यक्तित्वे वर्तते इति कृत्वा तद्व्यक्तित्वावच्छिन्न इदानीम् अन्यतरत्वमपि तादृशः व्यापकतावच्छेदक विशिष्ट पदेन एक्स गृह्यते स्म इत्येवं रीत्या अत्र अन्यतरत्वमपि व्यापकतावच्छेदक विशिष्टः धर्मः जातः। जातो न वा? जातः। अतः व्यापकतावच्छेदक विशिष्टः अन्यतरत्वं तद्भिन्नत्वं कुत्र अस्ति? तद्व्यक्तित्वे वर्तते इति कृत्वा अत्र लक्षण समन्वयः भवति। किन्तु एवं उच्यमाने इदानीं भवतां प्रश्नः स्यात्, यथा यत् अन्यतरत्वं गृहीतं, यद् अन्यतरत्वं गृहीतं खलु, तद्भिन्नत्वं यथा तद्व्यक्तित्वे वर्तते तद्वत् अस्मिन् विषयता द्वय वृत्ति यद् अन्यतरत्वम् अस्ति तत्रापि तद्भिन्नत्वम् अस्ति एव, अस्ति न वा? तर्हि पुनः व्यापकतावच्छेदक विशिष्टः धर्मः किं किम् विषयता विशिष्टः धर्मः अन्यतरत्व रूपो धर्मः जातः एव, न जातः। यतोहि इदानीं व्यापकतावच्छेदक विशिष्ट पदेन आद् गुणः इको यणचि इति सूत्रद्वय घटक शाब्दबोधीय विषयता द्वय वृत्ति अन्यतरत्वं गृहीतम्। तर्हि तद्भिन्नत्वं यथा तद्व्यक्तित्वे अस्ति तद्वत् आद् गुणः अतो गुणे इति शास्त्रद्वय घटक पद प्रयोज्य शाब्दबोधीय विषयता द्वय वृत्ति अन्यतरत्वे अस्ति न वा? अस्ति। तर्हि इदानीम् आद् गुणः अतो गुणे इत्यनयोः शास्त्रयोः वृद्धिरेचि इति शास्त्रं बाधकं भवेत्। एवं खलु? भवेत् इति दोषः वर्तते। दोषः अस्ति न वा? दोषः वर्तते। अतः अत्र द्वितीयः सम्बन्धः निवेशयितुं न शक्यते। नावगतम्? दोषः अस्ति न वा? अस्ति। किंच अत्र दोषः किंच यत्र एकस्य शास्त्रस्यैव बाधः इष्टः वर्तते, किन्तु
अन्यतरत्वेन रूपेण उभयोः शास्त्रयोः बाधः प्रसज्यते तत्रापि दोषः कुत्र तर्हि वारणादांगं बलीयः अस्याः परिभाषायाः व्याख्यान प्रसंगे नागेश भट्टेन इयर्ति इत्यादौ सर्व लक्ष्य प्राप्त यण अपवादत्वं वर्तते इति प्रांचः इति निर्णयः कृतः। प्राचीनानान्वये यणः इयर्ति इत्यादौ सर्वलक्ष्य प्राप्त यणः अपवादत्वं वर्तते कस्य अभ्यासस्यासवर्णे इति सूत्रस्य। अभ्यासस्यासवर्णे इति सूत्रम् इयर्ति इत्यादौ सर्वलक्ष्य प्राप्त यणः अपवादः वर्तते अभ्यासस्यासवर्णे इति विधिः एवं खलु इति प्राचीनानान्वये निर्णयः कृतः। इदानीं रीगतौ धातुः वर्तते अस्मात् धातोः जुहुत्यादिगणे अयं धातुः पठितः खलु तर्हि जुहुत्यादिगण पठितात् री धातोः लट् लकारे लटस्थाने तिबादेशे री ति इति जाते अत्र शप विकरणे जुहोत्यादिभ्यः श्लुः इति सूत्रेण श्लू कृते श्लौ इति सूत्रेण अत्र द्वित्वमपि प्राप्तं भवति अथ च सार्वधातुकार्धधातुकयोः इति सूत्रेण गुणः अपि प्राप्तो भवति परत्वात् गुणे कृते अर् ति इति जाते पश्चात् स्लौ इति सूत्रेण द्वित्वे कृते अर् अर् ति हलादिशेषे अ अर् ति अत्र अर्तिपिपर्त्योश्च इति सूत्रेण अर्तिपिपर्त्योश्च इति सूत्रेण अकारस्य स्थाने अभ्यास अकारस्य स्थाने वस्तुतः अर्तिपिपर्त्योश्च इति सूत्रेण अभ्यास ऋकारस्य इकारादेशस्य अर्तिपिपर्त्योः अभ्यासस्य इकारादेशः स्यात् अयमर्थः। तर्हि री धातोः अभ्यासः कः अस्ति अत्र अ तस्य स्थाने इ आदेशे इ अर् ति इति जाते अभ्यासस्यासवर्णे इति सूत्रेण इकारस्य स्थाने यङादेशे इय अर् ति वर्ण सम्मेलने इयर्ति इति रूपं भवति खलु। अत्र अस्यां प्रक्रियायाम् अभ्यासस्यासवर्णे इति सूत्रम् इ अर् अत्र यणः अपवादः वर्तते अस्ति न वा यणः अपवादः वर्तते तर्हि सर्वलक्ष्य प्राप्त यणः अपवादः क्वचित् अकत् सवर्णे दीर्घ इत्यस्यापि अपवादो भवति ईशतुः इत्यादि स्थले ईशतुः इत्यत्र ईशतु अभ्यासस्यासवर्णे इति सूत्रे असवर्ण ग्रहणमेव वारणादांगं बलीयः अस्याः परिभाषायाः ज्ञापकः वर्तते खलु। तर्हि यदि इयं परिभाषा न स्यात् तर्हि अंतरंगत्वात् सवर्ण दीर्घे कृते अंतरंगत्वात् अकत् सवर्णे दीर्घ इति सूत्रेण सवर्ण दीर्घे कृते अभ्यासस्य असवर्णे असवर्णे अचि परत एव अभ्यासस्य यङ आदेशः भवति खलु। तर्हि असवर्ण ग्रहणं किमर्थं वर्तते सवर्णे अचि परतः यङादेशः न स्यात् तद्व्यावृत्त्यर्थमेव तद्वारणार्थमेव किन्तु सवर्णे अचि परतः अंतरंगत्वात् अकत् सवर्णे दीर्घ इति सूत्रेण सवर्ण दीर्घ एव स्यात्। तथा च अभ्यासस्यासवर्णे इति सूत्रे असवर्ण ग्रहणं व्यर्थं भवेत् तदेव व्यर्थीभूय वारणादांगं बलीयः इमां परिभाषां ज्ञापयति। अकत् सवर्णे दीर्घ इति सूत्रेण विधीयमानः दीर्घः वारणः वर्तते अत्र अभ्यासस्यासवर्णे इति सूत्रेण विधीयमानः यङादेशः आंगं वर्तते एवञ्च वारणकार्यं बाधित्वा आंगकार्यस्य प्रबलत्वात् अत्र अंतरंगत्वात् परत्वात् वा अकत् सवर्णे दीर्घ इति सूत्रं
न प्रवर्तते। एवं खलु? तर्हि अभ्यासस्यासवर्णे इति सूत्रं यथा यणः बाधकः वर्तते तद्वत् अकः सवर्णे दीर्घ इत्यस्यापि बाधकः भवति न वा? परिभाषा ज्ञापन पुरस्सरम्। एवं खलु? तर्हि यत्र यत्र अभ्यासस्यासवर्णे इति सूत्र घटक अभ्यास पद प्रयोज्य शाब्दबोधीय विषयता वर्तते तत्र तत्र अकस् इको यणचि अकस्सवर्णे दीर्घ इत्येतत् सूत्रद्वय घटक पद प्रयोज्य शाब्दबोधीय विषयता अस्ति न वा? तर्हि अन्यतरत्वेन रूपेण अभ्यासस्यासवर्णे इति सूत्र घटक पद प्रयोज्य शाब्दबोधीय विषयता व्यापक विषयता अकस्सवर्णे दीर्घः इको यणचि। एवं खलु? इति सूत्रद्वय इति सूत्रीय शाब्दबोधीय विषयता द्वय वृत्ति अन्यतरत्वेन रूपेण व्यापक विषयता भवति। एवं खलु? एवञ्च तद्व्यक्तित्वमपि तद्व्यक्तित्वेन रूपेण यण अपि इको यणचि इति शास्त्रीय विषयता अपि व्यापक विषयता भवति। तर्हि अत्रापि किं किं लब्धम्? तद्व्यक्तित्वम् अथ च अन्यतरत्वम् इति लब्धम्। यथा सुप्तिङन्तं पदं यचीभं स्वादिषु सर्वनामस्थानेषु इत्यत्र तद्व्यक्तित्वमपि व्यापकतावच्छेदकं लब्धम् एवञ्च अन्यतरत्वमपि। यदा मध्ये स्वाश्रय विषयता अव्याप्य विषयता अवृत्तित्व संबंधस्य निवेशः कृतः तदा अन्यतरत्वस्य वृत्तित्वमेव भवति स्म इति कृत्वा अन्यतरत्वं व्यापकतावच्छेदक विशिष्टः न भवति स्म, कश्चन अन्यः। एवं स्थिति अत्रापि स्यात्। कुतः? अत्र पश्यन्तु। तद्व्यक्तित्वम् इको यणचि इति शास्त्रीय इक पद प्रयोज्य शाब्दबोधीय विषयता वृत्ति तद्व्यक्तित्वं व्यापकतावच्छेदकं भवति न वा? भवति। एवञ्च स्वव्यापकत्वम् अन्यतरत्वे वर्तते। द्वितीय संबंधस्य समन्वयः क्रियते खलु? स्वव्यापकत्वं तु अस्ति, स्वभिन्नत्वमपि अस्ति, किन्तु स्वाश्रय विषयता अव्याप्य विषयता अवृत्तित्वं न वर्तते। स्वपदेन तद्व्यक्तित्वं स्वाश्रय विषयता इको यणचि इति सूत्र घटक इक पद प्रयोज्य शाब्दबोधीय विषयता तस्याः विषयतायाः अव्याप्य विषयता अकस्सवर्णे दीर्घः इति सूत्र घटक सवर्णाच निष्ठ स्वाव्यवहित पूर्वत्व संबंधावच्छिन्न प्रकारता निरूपित अत्वावच्छिन्न शाब्दबोधीया विषयता भवति न वा? अकस्सवर्णे इको यणचि इति सूत्रस्य इको यणचि इति सूत्रीय इक पद प्रयोज्य विषयता भावाधिकरणे दैत्य अरि इत्यत्र अकस्सवर्णे दीर्घः इति शास्त्रीय अक पद प्रयोज्य शाब्दबोधीय विषयता अस्ति न वा? अस्ति चेत् स्वाभावाधिकरणे दैत्य अरि इत्यत्र अकस्सवर्णे दीर्घः इति शास्त्र घटक अक पद प्रयोज्य शाब्दबोधीय विषयतायाः सत्वेन तद्व्यक्तित्वावच्छिन्न विषयता इको यणचि इति सूत्र घटक इक पद प्रयोज्य शाब्दबोधीय विषयता तस्याः अव्याप्य विषयता अकस्सवर्णे दीर्घः इति सूत्र घटक अक पद प्रयोज्य शाब्दबोधीय विषयता भवति न वा? तद्वृत्तित्वमेव अन्यतरत्वे वर्तते, अवृत्तित्वं नास्ति। एवञ्च अन्यतरत्वं स्वाश्रय विषयता अव्याप्य विषयता अवृत्तित्व संबंधेन व्यापकतावच्छेदक तद्व्यक्तित्व विशिष्टः धर्मः अन्यतरत्वं न जातम्। तस्मात् अत्र कश्चन उदासीनः भवेत्, एक्स भवेत्, तद् भिन्नत्वं कुत्र अस्ति? अन्यतरत्वे वर्तते। तर्हि अन्यतरत्वावच्छिन्न व्यापकतावत् शाब्दबोध विषयताक शास्त्रयोः इको यणचि अकस्सवर्णे दीर्घः इति शास्त्रयोः बाधकः अभ्यासस्यासवर्णे इति सूत्रं स्यात्। तथा सति प्राचीनानां ग्रंथ विरोधः। यतोहि प्राचीनैः
सर्वलक्ष्य प्राप्त यणः एव अपवादत्वम् अभ्यासस्यासवर्णेति सूत्रे वर्तते। इको यणचि अकत् सवर्णे दीर्घः इति उभय शास्त्रयोः अपवादत्वम् अभ्यासस्यासवर्णेति सूत्रे न वर्तते इति प्राचीनाः मन्यन्ते। इदं मतं परिभाषेन्दुशेखरस्य मूले वारणादाङ्गम्बलीयः अस्याः परिभाषायाः व्याख्यानावसरे नागेशभट्टैः उक्तं वर्तते। इयर्थ इत्यादौ सकल लक्ष्य प्राप्त यण अपवादत्वम् इति प्राञ्चः। एवं खलु तर्हि प्राचीनानां ग्रन्थः विरुध्येत। एवञ्च यदि एवम् उच्यते तर्हि अत्र तु एकस्य अपवादत्वं चिकीर्षितं, तर्हि उभयोः अपवादत्वापत्तिः स्यात्, तर्हि प्राचीनानां ग्रन्थविरोधः। यत्र एकस्य अपवादत्वं चिकीर्षितं आद्गुणः इत्यस्यैव अपवादत्वं वर्तते वृद्धिरेचि इत्यत्र, किन्तु आद्गुणः अतो गुणे इत्यनयोः उभयोः शास्त्रयोः अपि अपवादत्वं प्रसज्येत इति कृत्वा तत्रापि दोषः इत्यरुचेर् आह यद्वा उत्तरपदत्वे चापदादि विधौ इति सूत्रस्य प्रत्याख्यान पक्षे। इदानीं द्वितीय संबंधस्य निवेशः कर्तुं न शक्यते चेत् राजन्यः इत्यत्र दोषः तदवस्थः यचिभम् इति सूत्रं प्रबाध्य सुप्त कः भवान् संग्रही अस्ति, त्यक्तुं न इच्छति। सर्वं गृहीत्वा त्यागः इत्यनेन इदं सूच्यते ग्रन्थिकृद्भिः, अन्ते गत्वा त्यागः एव करणीयः। महोदय एकम् अस्ति, द्वितीयसम्बन्धेन स्वव्यापकता वच्छेदक विशिष्टत्वं कुत्र नीतम्? द्वितीय यत् प्रतिपादितमासीत्, द्वितीय संबंधेन स्वव्यापकता अवच्छेदक वैशिष्ट्यम् अन्यतरत्वे न गच्छति। यतोहि अन्यतरत्वम् इको यणचि इति सूत्रीय शाब्दबोधीय विषयता अव्याप्य विषयता अकत् सवर्णे दीर्घा इति शास्त्रीय शाब्दबोधीय विषयता तादृश विषयता निरूपित वृत्तित्वमेव अन्यतरत्वे अस्ति, अवृत्तित्वं नास्ति इति कृत्वा द्वितीयः सम्बन्धः न गतः। अतः व्यापकतावच्छेदक वैशिष्ट्यम् अनेन संबंधेन स्वाश्रय विषयता व्याप्य विषयता अवृत्तित्व संबंधेन अन्यतरत्वे वक्तुं न शक्यते चेत् इदानीं द्वितीय संबंधस्य निवेशः न कर्तुं शक्यते। तर्हि पूर्वोक्तरीत्या स्वव्यापकत्व स्वभिन्नत्व इत्युभय संबंधेन स्वव्यापकतावच्छेदक विशिष्ट भिन्नत्वम् अयमेव अस्ति। तथा सति तत्र आद्गुणः इत्यादि स्थले तु दोषः न भवति, अत्रापि दोषः न स्यात्, किन्तु यचिभम् इत्यनेन सुप्तिङन्तं पदं राजन्यः इत्यत्र यचिभम् इत्यनेन सुप्तिङन्तं पदम् इत्यस्य बाधः न स्यात्। तथा च राजन्यः इत्यत्र सुप्तिङन्तं पदम् इति सूत्रेण पदसंज्ञायां न लोपः प्रातिपदिकान्तस्य इति सूत्रेण नकार लोपापत्तिः स्यात्। एवं खलु अयं दोषः तद्वस्थः। अस्य दोषस्य वारणाय अन्यः हेतुः दीयते। कः हेतुः? उत्तरपदत्वे चापदादि विधौ इत्यस्य प्रत्याख्यान पक्षे यचिभम् इत्यत्र सुप् इत्यनुवर्त्य सुबन्तस्यापि भसंज्ञा विधानेन यचिभम् इत्यस्य सुप्तिङन्तम् इत्येतद् बाधकत्वस्य दुर्वचत्वाच्च इति अस्ति। पठतु। उत्तरपदस्य च इत्यस्य प्रत्याख्याने यचिभम् इत्यत्र सुब् इति अनुवृत्त्या सुबन्तस्य भसंज्ञा विधानेन स्वातन्त्र्येण यचिभम् इत्यस्य सुप्तिङन्तम् इत्येतद् बाधकस्य दुर्वारत्वाच्च। दुर्वारत्वाच्च कि दुर्वचत्वाच्च अस्ति? अस्तु, इतः परं श्वः, इदानीं कालः जातः। एतावत्पर्यन्तं सम्यक् गृहीतं खलु? इदानीम् उत्तरपदत्वे चापदादिविधौ इत्यस्य कथं प्रसङ्गः अस्ति इति अहं श्वः बोधयिष्यामि।
दोषः वर्तते राजन्यः इत्यत्र दोषः अस्ति इति अवगतं खलु। तस्य दोषस्य वारणं कथं भवति इति श्वः निरूपयिष्यामि। तद् उत्तरपदत्वे चापदादिविधौ इत्यस्य प्रत्याख्यानं कथं कृतमस्ति इति दृष्टं भवद्भिः। भैया देख के आओ, सबके सब हमारे ऊपर ही लाद दोगे, हम परेशान हो गए हैं। 2 लाइन 4 लाइन से 2 घंटा में अधिक चलता ही नहीं है। आप लोग भी प्रयोग सिद्धि श्वः 4 वादबीजानि वर्तन्ते खलु, तर्हि रमे रमायाम एवं खलु, रमे रमायाम एवंच सर्वेषां इत्यादि प्रयोगानां प्रक्रियां दृष्ट्वा भवन्तः आगच्छन्तु, तेन अहं फटाफट कथयिष्यामि, भवताम् अवगमः भविष्यति। अन्यथा क्रमेण प्रक्रिया अपि निरूपणीया चेत् कालः गच्छति खलु। कुछ सहायता करो भाई, सब गुरु जी के ऊपर ही छोड़ करके। अस्तु। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ तत्सत्। श्रीरामकृष्णार्पणमस्तु। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्या स्वरूपान्ता शारदां प्रणमाम्यहम्। सा